जयतु संस्कृतम्। जयतु संस्कृतं धर्मभूतये, जयतु संस्कृतं लोकभूतये, जयतु संस्कृतं राष्ट्रभूतये, जयतु संस्कृतं विश्वभूतये। शिवराज महाभागाः कार्यक्रमम् अग्रे नयन्तु। ओम श्रौताद्वैतामृतां भुवीरानन्दितजगत्त्रयं विद्याधीशं सर्ववन्द्यं रामानन्दगुरुं भजे। शारदा शारदाम्भुज बदना बदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं प्रिया। नमो नमः सर्वेभ्यो विद्वद्वरेण्येभ्यः संस्कृतानुरागिभ्यः छात्रवर्येभ्यश्च नमो नमः। अहं शिवराज लामिछाने महेश संस्कृत गुरुकुलस्य छात्रः, अधुना नेपाल वेदविद्याश्रमस्य अध्यापकः अस्मि। अद्य अहम् अस्य कार्यक्रमस्य सञ्चालकत्वं बिभ्रत् उपस्थितो वर्ते। अद्य आषाढस्य प्रथमदिवसः। सङ्गणकयन्त्रं तत्र सैलेण्ट् विधीयताम्। गुरुप्रसाद गुरुमहाभागानाम् आगच्छन्नस्ति। अद्य आषाढस्य प्रथमदिवसः अस्ति। अद्य जयतु संस्कृतं दिवसः वर्तते। दिनमपि अद्य कालिदासवर्णितमेव मेघाश्लिष्टं वर्तते। अद्य जयतु संस्कृतं दिवसः। जयतु संस्कृतम् इति संस्था संस्कृतशिक्षाया अभ्युन्नतये चतुरधिक-द्विसहस्रतमे वैक्रमाब्दे आरब्धम् अभियानम् आसीत्। पश्चात् अनेन अभियानेन राणाशासनस्य बन्धनात् राष्ट्रं मोचयितुमपि महत् अवदानं विहितमासीत्। तदनन्तरं नैरन्तर्येण संस्कृतभाषायाः संस्कृतशिक्षायाश्च समुन्नतये प्रयतमाना वर्तते इयं संस्था। इदं वर्षमिदम् अस्याः संस्थायाः हीरकजयन्ती वर्षम् अस्ति। यद्यपि भौतिक्या समुपस्थित्या अस्मिन् वर्षे कार्यक्रमाणाम् आयोजनस्य सम्भावना नास्ति, तथापि अन्तःसञ्जालस्य माध्यमेन अनया संस्थया अस्मिन् वर्षे संस्कृतस्य अभ्युन्नतये भूरिशः कार्यक्रमाः समायोजिताः सन्ति। सम्भाषण प्रशिक्षण कार्यक्रमः एतेषु कार्यक्रमेषु प्रामुख्यं भजते। सम्भाषण प्रशिक्षण कार्यक्रमस्य माध्यमेन अनया संस्थया समेषां चेतसि, समेषां गृहे, समेषां मनसि संस्कृतस्य अभियानं स्थापितं वर्तते। अयं भागवती प्रदेशः भगवतः शङ्करस्य क्रीडाभूमिः अस्ति। इयम् अत्रैव भगवान् पशुपतिनाथः, भगवान् भूतभावनः पशुपतिनाथो विराजते। अत्रैव जगद्रक्षार्थं पीतकालकूटो भगवान् शङ्करः शीतलतां लेवे। अद्यापि भगवान् गोसाई कुंड तीर्थरूपेण राष्ट्रं रक्षन् वर्तते। अत्रैव आदि ज्योतिर्लिंगरूपेण भगवान् कुशेश्वरो विराजते। अत्रैव भगवान् कुशेश्वरो विराजते। एतावता एव नाम 64 संख्यकानि एव ज्योतिर्लिंगानि पुराणेषु वर्णितानि ज्योतिर्लिंगानि कुशेश्वर भीमेश्वरादयः ज्योतिर्लिंगानि सन्ति। तानि सर्वाणि अपि अस्मिन् एव प्रदेशे सन्ति। तेन अयं प्रदेशः समग्रतया भगवतः शङ्करस्य एव भूमिः अस्ति। अद्य वयं जयतु संस्कृतम् इति संस्थाया भागवती प्रदेश विभागेन समायोजितं सम्भाषण प्रशिक्षण कार्यक्रमम् आरब्धुम् उपस्थिताः स्मः। अस्य कार्यक्रमस्य सुसञ्चालनार्थं सभाध्यक्षतायै अहं सर्वप्रथमं जयतु संस्कृतं भागवती प्रदेश विभागस्य अध्यक्ष महोदयान् कृतविद्यावारिधिकान् प्राध्यापकान् नारायण प्रसाद खनाल महाभागान् सादरम् अनुरुणमि। गुरुवारु म्युट हुनुहुन्छ, हजुरले कुरुकुरु अगाडि जाँदा हुन्छ। एवं अस्मिन् कार्यक्रमे विद्याधीशानां ब्रह्मलीनानां गुरुचरणानाम् अंशेन देदीप्यमानः ब्रह्मविद्याया आलोकेन विद्योतमानः
अष्टोत्तरसहस्र श्रीकाः स्वामिपादाः रमणानन्दगिरिवर्याः समुपस्थिताः सन्ति। ये देवघट्टस्थस्य महेशसन्न्यासाश्रमस्य तत्सम्बद्धस्य महेशसंस्कृतगुरुकुलस्य अध्यक्षः वर्तन्ते। अहं प्रमुखेन आतिथ्येन इमां सभां सभाजयितुं स्वामिपादान् हार्दम् अनुरुणोमि। एवं च अस्माकं पुरः शिक्षा तथा मानव संसाधन स्रोतो विकास केन्द्रस्य महानिर्देशकाः वैकुण्ठप्रसाद अर्याल महाभागाः समुपस्थिताः सन्ति अथवा शिवराज गुरवः आम् ते सर्वे महाभागायाः अत्र ध्वनिपिधानमस्ति। ते स्वस्वस्थाने आसनग्रहणं कुर्वन्ति एव। तर्हि कार्यक्रमे भवान् मतलब भवान् अग्रे गम्यताम् इति अहं मन्ये। हामीले सबैलाई अनम्युट गर्न सक्दैनौँ। हजुरले कुरो आसन ग्रहण गराउँदै जानु होला। पछि गएर उहाँहरूको पालोमा हामीले फेरि उहाँलाई अनम्युट गर्नेछौँ। एवं च वैकुण्ठप्रसाद अर्याल महाभागः समुपस्थिताः वर्तन्ते। अहं विशिष्टम् आतिथ्यं स्वीकर्तुं वैकुण्ठप्रसाद अर्यालवर्यान् शिक्षा तथा मानव संसाधन स्रोतो विकास केन्द्रस्य महानिर्देशकान् सादरम् अनुरुन्धे। एवं शब्दशास्त्रं ब्रह्मशास्त्रं च आत्मसात् कृतवन्तो गुरुचरणः महेश संस्कृतगुरुकुलस्य प्राचार्यवर्यः श्रीमन् गुरुप्रसाद सुवेदी महाभागः अत्र आकारितः। अद्य अस्य कार्यक्रमस्य प्रमुख प्रशिक्षकत्वेन च विराजिताः सन्ति। अहं गुरुवर्यान् अस्य संभाषण प्रशिक्षण कार्यक्रमस्य प्रमुख प्रशिक्षकत्वेन आसनम् अलङ्कर्तुं सादरम् अनुरोदमि। एवं अद्य अस्माकं पुरः संस्कृतभाषायाः नेपाली भाषायाः संस्कृतसाहित्यस्य नेपाली साहित्यस्य च मूर्धन्येन वैदुष्येण अलङ्कृताः वाल्मीकिविद्यापीठस्य सह प्राध्यापकाः सम्मान्याः गुरवः ध्रुवप्रसाद भट्टराई महाभागाः समुपस्थिताः सन्ति। गुरवः अद्यतनस्य सम्भाषणकार्यक्रमस्य समीक्षकत्वं वोढुं सादरम् अनुरुध्यन्ते। एवं अत्र जयत संस्कृतं संस्थायाः केन्द्रीय महासचिवत्वम् अलङ्कृतवन्तः संस्कृतस्य अस्याः संस्थायाः अभ्युन्नतये नितरां प्रयतमानाः नवराज कट्टेल महाभागाः समुपस्थिताः सन्ति। अहम् एतान् गुरुवरान् आसनग्रहणार्थं सादरम् अनुरोदमि। एवं च समुपस्थितेभ्यः सर्वेभ्यः जयत संस्कृतं संस्थायाः पदाधिकारिभ्यः सर्वेषां प्रदेशानां जयत संस्कृत सम्बद्धेभ्यः अध्यक्षेभ्यः प्रदेश विभागस्य पदाधिकारिभ्यश्च यथायथम् आसनम् अलङ्कर्तुम् अहं सर्वान् सादरम् अनुरोदमि। एवं सर्वे संस्कृतानुरागिणः छात्राश्च स्वाधिष्ठितम् एव आसनम् अलङ्कर्तुं मया अनुरुध्यन्ते। पुनश्च गुरुकुलसम्बद्धान् सर्वान् अपि छात्रान् स्वस्थानम् अलङ्कर्तुं च अहम् अनुरोदमि। संस्कृतानुरागिणः वयम् अद्य अविलम्बेनैव संस्कृतसम्भाषण प्रशिक्षण कार्यक्रमे प्रवेक्ष्यामः। ततः पूर्वं वैदिकमन्त्राणाम् उच्चारणेन कार्यक्रमस्य औपचारिकं प्रारम्भं विधाय स्वागतगानेन सभ्यानां स्वागतं च विधातुं नैमिषारण्य गुरुकुलस्य बनेपास्थितस्य नैमिषारण्य गुरुकुलस्य छात्राः अनुरुध्यन्ते। दिव्यमणि गुरु नैमिषारण्य गुरुकुलस्य छात्राः तत्र मधुसूदन पराजुली महाभागाः अनुरुध्यन्ते। आम् अहं पश्यन् अस्मि। मधुसूदन पराजुली गुरु। आम् अहं पश्यन् अस्मि। अत्र नेपाली भाषायाम् अस्ति कि आङ्ग्लभाषायाम्? आङ्ग्लभाषायामेव। मधुसूदन पराजुली। मधुसूदन गुरु अनम्यूट विधीयताम्। प्रारभ्यताम्।
अनम्यूट विधीयतां मधुसूदन गुरु पुनः। नमो नमः। बागमती प्रदेश द्वारा समायोजितेऽस्मिन् संस्कृत प्रशिक्षण कार्यक्रमे सभापति पदम् अलङ्कुर्वाणाः सभापति महोदयाः प्रमुखातिथिरूपेण विराजमानाः प्रमुखातिथयः अन्ये विद्वांसाः अद्य वयं नैमिषारण्य संस्कृत गुरुकुलस्य छात्राः भवद्भ्यः स्वागतं व्याहरामः। स्वागतं मानवासायां तदीयं स्वागतं महामहनीयमेधाविं त्वदीयं स्वागतं दिनं न धन्यतममेतत् येन मङ्गलमयीते वयं यत् बालकायेते त्वदीयं स्वागतं महामहनीयमेधाविं त्वदीयं स्वागतं चित् भावना वाचिर्न काचित् सारणा वासुमाञ्जलिवे त्वदीयं स्वागतं महामहनीयमेधाविं त्वदीयं स्वागतं किमधिकं ब्रूमहे श्रीमन्निवेदन एतदेवैकं विस्मृतिं नेया त्वदीयं स्वागतं महामहनीयमेधाविं त्वदीयं स्वागतं त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं महामहनीयमेधाविं त्वदीयं स्वागतं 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 स्वागतं। धन्यवादाः। धन्यवादार्हाः सन्ति नैमिषारण्य गुरुकुलस्य छात्राः। अहम् एतेभ्यः स्वागतगानस्य कृते हार्दान् धन्यवादान् व्यनज्मि। इतः परं जयतु संस्कृतं संस्थायाः अस्य कार्यक्रमस्य उद्देश्य कथनेन साकं सर्वान् उपस्थितान् स्वकीयमन्तव्येन स्वागतं विधातुं जयतु संस्कृतं संस्थायाः केन्द्रीय महासचिवः नवराज कट्टेल महाभागः अनुरुध्यन्ति। जयतु संस्कृतं धर्मभूतये जयतु संस्कृतं राष्ट्रभूतये लोकभूतये जयतु संस्कृतं राष्ट्रभूतये जयतु संस्कृतं विश्वभूतये। नमो नमः। अस्य कार्यक्रमस्य अध्यक्ष महोदयाः प्रमुख प्रशिक्षकाः एवं च प्रमुखातिथयः विशिष्टातिथयः अन्ये अस्माकम् आमन्त्रणं स्वीकृत्य समागताः तथैव प्रशिक्षार्थिनः अहं जयतु संस्कृतम् इति संस्थातः मत्तः मम पक्षतः स्वागतं व्याहरामि। स्वागतं सुस्वागतं सुस्वागतम्। भवन्तः जानन्ति एव जयतु संस्कृतम् इति इयं संस्था नैरन्तर्येण संस्कृतस्य उत्थानाय कार्यक्रमाणि कुर्वन्ती अस्ति। अस्याः संस्थायाः अनेकानि कार्याणि सन्ति।
अनेकेषु कार्येषु संस्कृत संभाषण शिबिरम् अपि एकं तत्र कार्यम् अस्ति। अस्माभिः पूर्वतः पश्चिमपर्यन्तं सर्वेषु प्रदेशेषु तत्र 6 प्रदेशेषु एव संस्कृत संभाषण प्रशिक्षण कार्यक्रमं सञ्चालितम्। अधुना अन्तिम बागमती प्रदेशे वयम् अस्य कार्यक्रमस्य समाप्तिं तत्र करिष्यामः। अस्मिन् प्रदेशात् सप्तम एव तत्र 7 प्रदेशेषु एव संस्कृत संभाषण शिबिरस्य सञ्चालनं भवति। तत्पश्चात् पुनः अस्माकं कार्यक्रमः अस्ति शिक्षक प्रशिक्षण कार्यक्रमः अस्ति। तच्च पश्चात् भविष्यति एव। जयतु संस्कृतम् इति संस्था खलु तत्र ये संस्कृतस्य पुस्तकं लिखन्ति, काव्यं लिखन्ति, तत्र नाटकानि लिखन्ति, तेषां कृते पुरस्कारस्य व्यवस्था अनया संस्थया विहिता अस्ति। तथैव प्रतिवर्षं इयं संस्था पुस्तकानि प्रकाशयति। अधुना पर्यन्तं 20 संख्यकानि तत्र पुस्तकानि अनया संस्थया प्रकाशितानि सन्ति। तथैव पत्रिका जयतु संस्कृतम् इति पत्रिका अपि अनया एव संस्थया प्रकाशिता अस्ति। एवं रूपेण तत्र अनेका च गोष्ठी इयं संस्था सम्पादयति। तत्र अनवरत रूपेण आषाढस्य प्रथमदिवसे इयं संस्था जयतु संस्कृतम् इति कार्यक्रमः, जयतु संस्कृतम् इति दिवस सर्वदैव तत्र सम्पादयति। तच्च अनेकैः कार्यक्रमैः संयोज्य जयतु संस्कृतं दिवस मान्यते स्म। परन्तु गतवर्षे अस्मिन् वर्षे च तत्र कोरोना कारणात् तत्र ते सर्वे च कार्यक्रमाः अवरुद्धाः जाता। तथैव अस्माभिः तत्र नाटकानां सङ्कलनं विहितम्, एकाङ्किनां सङ्कलनं विहितं। तानि नाटकानि तत्र रूपकाणि च क्रमशः प्रकाशपथम् आयान्ति इति अस्माकं प्रकाशनस्य अभियानम् अस्ति। तथैव अनया एव संस्थया तत्र प्रयत्नेन तत्र गोरखापत्रे अपि संस्कृत पृष्ठस्य प्रकाशनं जायमानम् अस्ति एव। भवन्तः तत्र द्रष्टुं शक्नुवन्ति। तथैव अनया संस्थया प्रयासेन नेपाल टेलिविजन इत्यतः तत्र प्रति शनिश्चरवासरं संस्कृतस्य समाचाराः तत्र प्रसार्यन्ते। तथैव अनेकासु संस्थासु च तत्र संस्कृतस्य कार्यक्रमस्य कृते इयं संस्था अनवरततया तत्र प्रयत्नरता अस्ति। अस्मिन् एव क्रमे अनया संस्थया संस्कृत संभाषण शिबिरस्य तत्र देशव्यापी व्यवस्था विहिता अस्ति। अधुना वयम् अन्तिम प्रदेशे तत्र सर्वेषु प्रदेशेषु अयं कार्यक्रमः सम्पन्नः। अधुना अन्तिम रूपेण अयं कार्यक्रमः बागमती प्रदेशे सञ्चालितः अस्ति। तत्र अस्माकम् इयं धारणा अस्ति तत्र संस्कृतं यत् अस्माकं पूर्वजानां धनम् आसीत्, पूर्वजानां विद्या आसीत्, अत्र एव ऋषिभिः तपः चक्रु। तत्र एषा सिद्धस्थली अस्ति, एषा देवस्थली अस्ति, एषा तत्र वेदभूमिः अस्ति। अत्र देवैः तत्र भाषितं देववसनं देवभवनम् अत्रैव अस्ति। अतः हिमालयस्य कुक्षौ एव संस्कृतस्य उद्गमो जातः। वेदव्यास ऋषि अत्रैव समजनि, याज्ञवल्क्य ऋषि अत्रैव समजनि, भारद्वाजस्य तप आश्रमः अत्रैव विद्यते, गौतमस्य आश्रमः अत्रैव विद्यते। अत्र अनेकेषां तत्र ऋषीणाम् आश्रमाः अत्र नेपाले सन्ति। तत्र वेदेषु अपि नेपालस्य स्थानसङ्केतं प्राप्तुं शक्यते। तत्र स्कन्दपुराणे तत्र हिमवत्खण्डे च नेपालस्य नेपालानाम् अनेकासां नदीनां तत्र पर्वतानां तत्र जलाशयानां
नद नदीनां च उल्लेखः विद्यते। अतः इयं भूमि देवभूमि अस्ति, इयं भूमि खलु तपः भूमि अस्ति। अतः अस्यां भूम्यां स्थित्वा वयं संस्कृत पठनं पाठं न कुर्मश्चेत् अस्माकं जीवनम् अपि व्यर्थं भविष्यति। अतः अस्माकं पूर्वजानां तत्र यत् चिन्तनम् आसीत् अस्ति, यत् दर्शनम् आसीत् अस्ति, यानि च पुस्तकानि तैः लिखितानि सन्ति, तानि सर्वाणि पुस्तकानि दर्शनानि च संस्कृतभाषायां निबद्धितानि सन्ति। अतः संस्कृतस्य ज्ञानेन तत्र इतिहासस्य ज्ञानं भवति, अस्माकं पूर्वजानां ज्ञानं भवति, वेदस्य, पुराणस्य, महाभारतस्य, रामायणस्य च ज्ञानं भवति, गीताया तत् ज्ञानं भवति, तथा गीताया अर्थं बोद्धुं शक्यते। अतः संस्कृतस्य प्रसारे वयं संलग्नाः स्मः। सनातन वैदिक धर्मस्य मूलद्वारम् एव संस्कृतम् अस्ति। यदि मूलद्वारं न स्यात् तत्र सनातन वैदिक धर्मस्य तत्र प्रकोष्ठे वयं गन्तुं नैव पारयामः, सनातन वैदिक धर्मस्य गृहे वयं गन्तुं नैव पारयामः। अत्र द्वारं समुद्घाटनाय एषः प्रयत्नः विहितः अस्ति। अतः अस्माकम् इयम् इच्छा अस्ति, नेपालस्य ग्रामे ग्रामे, जनपदे जनपदे, गृहे गृहे, जने जने एव संस्कृतं भूयात्। तत्र नदीषु नदीषु, पर्वतशिखरेषु शिखरेषु, तत्र ग्रामेषु ग्रामेषु संस्कृतस्य गुञ्जनं भवेत्, संस्कृतस्य नर्तनं भवेत्, संस्कृतस्य गायनं भवेत् इति अस्माकं मनसि इच्छा वरीवर्ति। तथैव इति धिया एव अयं कार्यक्रमः सञ्चालितः अस्ति। तथैव तत्र आगामी जनगणनायां च तत्र संस्कृतभाषा मम मातृभाषा अस्ति इति ये च जनाः संस्कृत विज्ञासन्ते, ये च संस्कृतस्य अनुयायिनः सन्ति, ये च संस्कृतस्य प्रेमिणः सन्ति, तैः तत्र लेखनीयं। तत्र जनगणनायां पूर्वजानां भाषा, पूर्वपुर्खाहरूको भाषा, मातृभाषा र चाहिँ द्वितीय भाषा इति तत्र प्रकोष्ठाः सन्ति। तत्र तेषु ये च संस्कृतज्ञाः सन्ति, संस्कृतस्य अनुयायिनः सन्ति, संस्कृतस्य छात्राः सन्ति, ते तत्र अवश्यमेव तत् लिखेयुः इति अस्माकं धारणा अस्ति। तथैव अस्माकम् एव प्रयासेन, समेषां विदुषां प्रयासेन, संस्कृतज्ञानं प्रयासेन, संस्कृत अनुरागिणां प्रयासेन तत्र नेपाल सर्वकारेण प्रथमकक्षात अष्टमकक्षापर्यन्तं स्थानीयभाषा, स्थानीयविषय वा संस्कृत इति विषयम् अधिकृत्य तत्र संस्कृत विषयः तत्र स्वीकृतः अस्ति। तत्र ग्रामेषु ग्रामेषु, विद्यालयेषु विद्यालयेषु च तत्र संस्कृतस्य पठन पाठन भवेत्। दृशानां तत्र संस्कृतस्य अनुरागिणां तत्र प्रयासेन तत्र ग्रामेषु ग्रामेषु विद्यालयेषु च संस्कृतस्य पठन पाठनं भवति, तत्र प्रयासो विधेय इति धिया च अयं कार्यक्रमः अस्माभिः कृतः अस्ति। तथैव तत्र अस्माकम् अन्य अस्ति यत् इति धिया अस्माभिः अयं कार्यक्रमः समायोजितः अस्ति। इत्येव कथयन् अहं विरमामि। त मैले यहाँहरूलाई केही संस्कृतमा भनी, त हामीले चाहिँ गाउँ गाउँमा संस्कृत पुर्याउनु छ, घर घरमा संस्कृत पुर्याउनु छ। आफ्नै घरबाट विस्थापित हुन लागेको हजुरबालाई फेरि घरमै चाहिँ फर्काउनु परेको छ, घरबाट विस्थापित हुन लागेको हजुरआमालाई फेरि घरमै स्थापित गराउनु परेको छ। त चाहिँ हामी चाहिँ आफ्नै घरमा चाहिँ निर्वासित भएको चाहिँ हजुरआमा हजुरबाको जस्तै हालत अहिले संस्कृतको भएको हुनाले हामी चाहिँ अब फेरि चाहिँ हामी हजुरबा र हजुरआमाले आफ्नै घरमा चाहिँ स्थापित गर्न चाहन्छौँ। त्यसै गरी चाहिँ नेपालीहरूको घर घरबाट, मनमनबाट, जनजनबाट विस्थापित हुन लागेको संस्कृतलाई हामी घर घरमा स्थापित गराउन चाहन्छौँ, जनजनमा स्थापित गराउन चाहन्छौँ, मन मनमा स्थापित गराउन चाहन्छौँ। त्यसको लागि नै हामीले यो प्रयत्न गरेका हौँ। यहाँहरू सबैले यो प्रयत्नलाई साथ दिनुभयो भने हामी चाहिँ अगाडि बढ्न सक्छौँ। हामी नेपाली यो संस्कृत भाषालाई नेपालको चाहिँ एकदमै महत्त्वपूर्ण भाषाको रूपमा स्थापित गर्न सक्छौँ। दक्षिण एसियाकै सम्पर्क भाषाको रूपमा स्थापित गर्न सक्छौँ। यहाँहरू सबैलाई थाहा छ हिब्रू भाषा चाहिँ लोप प्राय भइसकेको थियो, तथा इजरायलीहरूले आफ्नो राष्ट्र पनि बनाए र हिब्रू भाषालाई चाहिँ जनजनमा
तर चाहिँ निमा स्थापित गरेर राष्ट्र भाषाको रूपमा खडा गरे। भने हाम्रो संस्कृत बाङ्मय त चाहिँ निमा 20-25 हजार किताबहरू लेखिएको छ र अत्यन्त समृद्ध छ। भाषाको दृष्टिकोणले, शब्दको दृष्टिकोणले, व्याकरणको दृष्टिकोणले यसका अनेक पक्षहरू छन्। त्यसलाई हामी सबैले प्रयत्न गऱ्यौँ भनेदेखि स्थापित गर्न सक्छौँ र त्यसले हामीलाई, हाम्रो समाजलाई, हाम्रो राष्ट्रलाई जोड्ने काम गर्दछ। हिमाललाई जोड्छ, पहाडलाई जोड्छ, तराईलाई जोड्छ र सबै जात जाति भाषा भाषीका सबै बन्धु बान्धवहरूलाई संस्कृतले चाहिँ जोड्ने काम गर्दछ। त्यसो भएको हुनाले हामी संस्कृतको सन्देश गाउँ गाउँमा, घर घरमा, जन जनमा पुर्याउन चाहन्छौँ। त्यसरी यो प्रयत्न गरेका हौँ। धन्यवाद। जयतु संस्कृतम। धन्यवादाः गुरुदेव। वयम् उद्घुष्टात् समयात् अर्धघण्टातोपि अधिकेन समयेन विलम्बिताः जाताः स्म। तेन कारणेन इतः परम् विलम्बेनैव अद्यतनं संभाषण प्रशिक्षण कार्यक्रमं वयं प्रविशामः। अस्य कार्यक्रमस्य प्रमुख प्रशिक्षकान् समादरणीयान् गुरुचरणान् गुरुप्रसाद सुवेदी वर्यान् अद्यतनस्य प्रशिक्षण कार्यक्रमस्य आरम्भार्थं सादरं सप्रणिति च हार्दम् अनुरोधयामि। अस्तु। संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु। आदर्शवाक्यम् अस्माकं बागमती प्रदेशद्वारा आयोजिते 15 दिवसात्मके संस्कृत संभाषण प्रशिक्षणे सर्वान् अपि अहं नौमि। सर्वेषां कृते अहं स्वागतं व्याहरामि। अहमस्मि देवघट्टतः गुरुप्रसाद सुवेदी, महेश संस्कृत गुरुकुल विद्यापीठ सम्बद्धः अस्मि। सर्वान् अपि अहं नौमि। सर्वेषामपि पुनः स्वागतं व्याहरामि। आरम्भे मङ्गलाचरणं कुर्मः। ओ भवन्तः अपि उच्चारणं कुर्वन्तु। अहं वदामि शनै शनै। ॐ सहना भवतु। ॐ सहना भवतु। सहनौ भुनक्तु। सहनौ भुनक्तु। सह वीर्यं करवावहै। सह वीर्यं करवावहै। तेजस्वी नावधीतमस्तु। तेजस्विनावधीतमस्तु। मा विद्विषावहै। मा विद्विषावहै। ओम शांतिः शांतिः शांतिः। ॐ शान्तिः शान्तिः शान्तिः। अस्तु। अस्माकम् इयं जन्मभूमि, अस्माकम् एष देशः। अत्र सोमसूर्यध्वजोपेता, सर्वोच्च शिखरान्विता, सुशीतलजला, सस्यश्यामला, विपुला, शुभा अस्माकं जननी अस्ति। तां जननीं वयं नमामः। इतः परं संस्कृत जननी वन्दनां कुर्मः। पठामि संस्कृतं नित्यम्। वदामि संस्कृतं नित्यम्। वदामि संस्कृतं सदा। वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक्। ध्यायामि संस्कृतं सम्यक्। वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। अद्य आरंभ दिवसः अस्ति। अतः वन्दनाय श्लोकः अस्ति। गुरुवन्दनामपि कुर्मः, गुरुस्मरणं कुर्मः। अनन्तरं भवतां सर्वेषां कृते नमो नमः उच्चारयन्तु। नमो नमः। नमो नमो नमः। नमो नमः। अस्तु।
नमो नमः इति संस्कृते भवति, नमस्ते इति स्थाने नमस्ते इत्यपि वक्तुं शक्यते। अस्माकं एषः कार्यक्रमः व्याकरणस्य ज्ञानस्य कृते न, व्याकरणस्य ज्ञानं तु विद्यालये भवति, अन्यत्र भवति। अत्र अस्माकं एषः कार्यक्रम भाषा ज्ञानं, संभाषण ज्ञानं, संस्कृत संभाषण, संभाषणं जानाति वा? संभाषण ज्ञानं, वार्तालाप ज्ञानम्। एतदर्थं वयं वार्तालापं कुर्मः, पठनं न कुर्मः। पठने तु पुस्तकस्य आवश्यकता भवति। अ इ ओ न ऋ ऋक् ए औ ऐ औ काठिन्यं भवति भो। यथा जस्तै बालकः मातरं दृष्ट्वा मातुः शब्दं श्रुत्वा जानाति, व्याकरणस्य आवश्यकता नास्ति, तत्र शब्दरचनाया प्रयासः नास्ति। केवलम् उपयोगी शब्दानां कति सजिलो छ, केवलम् उपयोगी शब्दानां प्रयोगेण। अतः वयं केवलं प्रयोगं कुर्मः श्रुत्वा श्रुत्वा। नमस्ते नमो नमः इति श्रुत्वा श्रुत्वा ज्ञायते, सुनि सुनिकन श्रावं श्रावम् इति वदन्ति। श्रुत्वा श्रुत्वा वयं जानीमः। अस्तु, अत्र अभिवादनवाक्यम् अन्यतपि भवति, नमो नमः इत्यपि भवति, नमो नमः। अस्तु, एवमेव नमस्कारः इत्यपि भवति, अभिवादये इत्यपि वक्तुं शक्यते। एवमेव नमामि, नमामि वदन्तु भवन्तः अपि, नमामि, नमस्करोमि, वन्दे देवमुमापतिं, वन्दे यस्तो पनि हुन्छ नमस्कारका लागि। कति शब्दाः सन्ति? 4 शब्दाः सन्ति। षट्, नमो नमः, नमस्कारः, अभिवादये, नमामि, नमस्करोमि, वन्दे। नमस्कारार्थम् एतेषां शब्दानाम् उपयोगः भवति। अभिवादनेन बलं वर्धते, अभिवादनेन आयु वर्धते, अभिवादनेन विद्या वर्धते, विद्या ज्ञानं वर्ष, अभिवादनेन कीर्ति वर्धते, अभिवादनस्य प्रयोजनं, प्रयोजनानि 4 कुरा अभिवादनबाट हुन्छन्। आयु, विद्या, यशः, बलं 4 वर्धन्ते। अतः अभिवादने एतेषां शब्दानां प्रयोगः। अस्तु, इतः परं परिचयं कुर्मः। परिचयस्य आवश्यकता भवति। के असजिलो लागेको छ? यहाँ तल लेख्नुस् त कसैको हिम्मत छ भने, के बुझिएन भनेर। अहिलेसम्म त्यस्तो खालको कमेन्ट आएको छैन सर, अहिलेसम्म आएको छैन। परन्तु यः संस्कृतं श्रुत्वा बुझिएन इति वदति, स बोर्डिंग विद्यालये गत्वा वक्तुं शक्नोति, तत्रापि पठनेन भाषा ज्ञानं न भवति इति विचार्य पढेर हुँदैन भनेर तत्र आङ्ग्ल भाषाया सम्भाषणे अनिवार्यं भाषणीयम् इति नियमः अस्ति। यथा भाषा ज्ञानाय स नियमः आवश्यकः। अस्माकं विश्वविद्यालये, अस्माकं महाविद्यालये संस्कृतं पठित्वा अपि संस्कृतं वक्तुं न शक्नुवन्ति। किमर्थं? सम्भाषणं न श्रुतं, सुनेकै छैन। अतः सम्भाषणं न श्रुतम्, अतः भाषा ज्ञानं कदापि न आगच्छति। अहं सर्वं कर्तुं अत्र नदी अस्ति समीपे, देवघट्टे अत्र नदी अस्ति। नद्या तरणं कथम् इति अहं नियमं जानामि। तत्र जलपानं न करणीयं, तत्र हस्तचालनं करणीयं, बुझ्नु भएको छ नि? पादचालनं करणीयं, नदी पारगमने जलपानं न करणीयं, शनै शनै चालनं करणीयम् इति अहं सर्वं नियमं जानामि। परन्तु अभ्यासः नास्ति, यतोहि अहं
स्वयं न चालयामि। तथैव सम्भाषणस्य अभ्यासः नास्ति, व्याकरणस्य ज्ञानं बहु अस्ति, एतेन कोऽपि लाभः न भवति। अतः व्याकरण ज्ञानं पश्चात् इदानीं सम्भाषणं। भवन्तः अपि प्रतिज्ञां कुर्वन्तु, इतः परम् अहं सम्भाषणं करोमि। यथा वयं मम मित्रमपि अस्ति, परामर्शं कृत्वा सल्लाह गरेर कदाचित् नारायणघट्टं गच्छामः। तत्र एकः अग्रद्वारतः बसयानं प्रति प्रविशति। बसयानस्य अग्रभागस्य द्वारतः एकः प्रविशति, अपरः पृष्ठभागस्य द्वारतः प्रविशति। द्वयोर्मध्ये संवादः भवति। अरे नमो नमः, भवतः नाम किं, भवान् कुतः आगतः, परिचयः भवति। तत्सर्वं शृण्वन्ति। तत्र जनाः सन्ति, सर्वे अपि शृण्वन्ति। अरे किं वदन्ति एते? एकः अन्य वदति एषः संस्कृतं वदति, अन्य वदति संस्कृतमपि वदन्ति, अन्य वदति हा एते तु वदन्ति। श्रावं श्रुत्वा श्रुत्वा अभियानं प्रचलति, तरङ्गः आयाति। अतः भवन्तः अपि यदि संस्कृतस्य प्रचारम् इच्छन्ति तर्हि सम्भाषणं कुर्वन्तु, ततः पूर्वं शृण्वन्तु। संस्कृतं तु न जानामि, संस्कृतं तु न बुझ्यते, बुझ्येन, नेपाली भाषायां वदतु इति भवन्तः संस्कृतस्य तत्र मूलकर्तनं कुर्वन्ति। फेदकार्तै हुनुहुन्छ। संस्कृतं तु कठिनं भवति, नेपाली भाषायाम् अनुवादः इति पाठकः अपि छात्रः अपि यः अनुवादम् इच्छति स संस्कृत भाषाया भाषिकत्वस्य मूलकर्तनं कुर्वन्ति। अतः श्रद्धापूर्वकं शृण्वन्तु, विचारयन्तु, अनन्तरम् अनुवदनस्य अभ्यासं कुर्वन्तु। अनुवदनं पश्चात् वदनस्य सम्भाषणस्य अभ्यासं कुर्वन्तु इति अहम् अनुरोधामि। अस्तु, इतः परं परिचयं कुर्मः। अद्य प्रथमः दिवसः किल अद्य प्रथमः दिवसः किल रोहिणीराजा शिवराजः, अद्य प्रथमः दिवसः किल? आम्, प्रथमः दिवसः। वदन्तु। आम्, प्रथमः दिवसः। अद्य प्रथमः दिवसः किल? वदतु। आम्, अद्य प्रथमः दिवसः अस्ति। उत्तमम् उत्तमम्। परिचयं कुर्मः वा? सहभागिनां सम्बोधय किं गुरवः? नहीं, वदतु। आम्, परिचयं कुर्मः वा? आम्, वदन्तु। आम्, परिचयं कुर्मः। आम्, परिचयं कुर्मः। शोभनम्। आम्, एवं वा? आम्। आम्, अद्य आषाढस्य प्रथम दिवसः वा? वदतु। आम्, अद्य आषाढस्य प्रथम दिवसः अस्ति। उत्तमम् उत्तमम्। क्रियापदस्यापि तावत् आवश्यकता नास्ति, अस्ति इति तु भवतु पश्चात्। आम्, अद्य आषाढस्य प्रथम दिवसः। अस्तु, परिचयं कुर्मः। मम नाम, अत्र गौरवः इति वदामि, मम नाम गौरवः। मम नाम गौरवः। आत्मनाम गुरुर्नाम इति न वक्तव्यम् इत्यपि अस्ति, बारम्बारं वक्तव्यम्, अतः किञ्चित् परिवर्तनं करोमि। मम नाम गौरवः। भवतः सम्यक् स्मरन्तु, भवतः नाम किम् अस्ति इत्यस्य आवश्यकता नास्ति। भवतः नाम किं? प्रश्न। मम नाम गौतमः। भवतः नाम किं? कोऽपि सम्भाषणं कर्तुम् आगच्छतु, पुरुषः महिला। इमन अधिकारी, भवान् आगच्छतु। महोदय आगच्छतु कृपया। इमन अधिकारी अन्म्यूट विधीयताम्, ध्वनि उद्घाट्य आगच्छतु। तर्हि गणेश पौडेल, भवान् आगच्छतु। गणेश महोदयः। नमो नमः गुरुदेव, सर्वेभ्यो नमो नमः। नमो नमः। मम नाम गौरवः। भवतः नाम किं? मम नाम गणेशः। उत्तमम्। मम नाम इत्यत्र विसर्गः न भवतु। मम नाम गणेशः। पृच्छतु। मम नाम गणेशः।
मम नाम गणेशः। पृच्छतु, प्रश्नं करोतु। भवतः नाम किम्? भवतः नाम किम्? भवतः नाम किम् उच्चारणमपि संस्कृतानुकूलं स्यात्। अस्तु, मम नाम किम्? भवत्याः नाम किम्? पश्चात् शनै शनै क्रमशः। मम नाम गुरुप्रसादः। भवत्याः, महिला कापि आगच्छतु। भवत्याः नाम किम्? भवत्याः उच्चारणं, तत्र उच्चारणे विसर्गस्य एवं च तत्र ध्वनिः, अत्र विचारः सम्यक् भवतु। यथा विभाषा ढकाल। संस्कृतस्य संस्कृतानुकूलम् उच्चारणम्। अस्तु, विभाषा ढकाल भवती आगच्छतु। दिवासा भवती कृपया आगच्छतु। नमो नमः। मम नाम गुरुप्रसादः। भवत्याः नाम किम्? मम नाम विभाषा। उच्चैश्वरेण वदतु। उच्चैश्वरेण। अस्तु, भवत्याः नाम, मम नाम विभाषा। अस्तु, मम नाम पूर्णिमा। अस्तु, मम नाम जानकी। भवत्याः नाम किम्? भवतः नाम किम्? अस्तु, अत्र उपहासरूपेण वयं वदामः। एषा पृच्छति तव नाम, भवतः नाम किम्? स वदति मम नाम किम्, यतोहि स किम् अस्ति। परिचयस्य अन्यः प्रकारः अस्ति। अब अर्को तरिका है, एउटा मम नाम, अर्को अहम। सिधै अहम गौरवः। भवान् कः? अहम जीवनः। उत्तमं। पृच्छतु पुनः, भवान् कः? भवान् कः? उत्तमम्। अहम रमेशः। एकैकम् उच्चारणं करोतु कोऽपि। आम्, अत्र सुशीला निरौला भक्तपुरतः। अस्तु, सुशीला महोदया आगच्छतु कृपया। नमो नमः गुरुवर। नमो नमः। पृच्छतु। मम नाम गुरुप्रसादः। भवत्याः नाम किम्? मम नाम सुशीला। उत्तमं। मम नाम सुशीला। अहम गुरुप्रसादः। भवती का? अहम सुशीला। वदतु। सुशीला इति उच्चारणं भवति। सुशीला, सुशीला इति वेदस्य उच्चारणमिव संस्कृतस्य उच्चारणं किल सर्वत्र। अस्तु, अहम सुशीला। भवान् कः इति पृच्छतु। प्रश्न गर्नुहोस्। तत्र कोलाहलम् आगच्छन् अस्ति। भवान् कः गुरुवर? अस्तु, पृच्छतु भवान् कः। उत्तमम्, उत्तमम्। अस्तु, एकैकम् अत्र यः मया तत्र दृश्यपटलं यत् मया साधितम् अत्र अस्माकं कृते, तत् अत्र सुरक्षितं न अभवत्। अद्य विद्युतः व्यवस्था नास्ति, अतः अहं पूर्वतनमेव कार्यं करोमि, यतोहि मया नवीनं किमपि करणीयम् आसीत्। अस्ति, अद्य न कृतम्। किमपि बहु साधितम् आसीत्। इतः परम् एष इत्युक्ते समीपे अस्ति। एष माने यो, नजीक, समीपे अस्ति। एष रामः। एष बालकः। एष आचार्यः। एष धनञ्जयः। एष रोहिणीराजः। एष छात्रः। एष शिक्षकः। एष वैद्यः। एष रुग्णः। किमपि किमपि किमपि। इतः परम् एकैकं मेलयित्वा वदामः। बालकः, छात्रः। अस्तु, अहं किमपि सूचयामि। बालकः अस्ति, अथवा रामः पठति, आचार्यः वसति, अस्ति जानन्ति, पठति इति जानाति वा? वसति बस जानाति, खादति जानाति। किं खादति इत्यस्य अनुवादः आवश्यकः वा? बुझ्येन? पिबति, जलं पिबति। जलं पिबति। खादति, खादति। वस्त्रम् अंगुलीयकं धारयति, धारयति।
अहम धारयामि परन्तु धारयति वदतु। मालां धारयति, धारयति उच्चारणं करोतु। धारयति। धारयति। अस्तु। तिलकं धारयति, धारयति वदतु। तिलकं धारयति। धारयति। एवं एकां सूचनां वदामि। संस्कृते यदि क्रियापदस्य ज्ञानं न भवति तर्हि उपायं सरलः उपायः अस्ति। अस्ति करोति इति जानातु, अन्यस्य आवश्यकता नास्ति। अस्ति करोति। यथा धारयति इति न ज्ञातं तर्हि धारणं करोति, भोजनं करोति। प्रसादयति इति काठिन्यं, प्रसाधनं करोति। दर्शनं करोति, करोति। उपायः अस्ति। करोति इत्युक्ते सति सर्वेषामपि संग्रहः भवति। एवमेव, परन्तु केचन शब्दाः, कानिचन क्रियापदानि अस्माभिः पठनीयानि, अस्माभिः कानिचन क्रियापदानि ज्ञातव्यानि सन्ति। अतः एतानि क्रियापदानि अत्र वदन्तु। अहं वदामि, पश्चात् वदन्तु, अनन्तरं योजना भवति। अस्ति उच्चारणं कुर्वन्तु। अस्ति छ, अस्ति। पठति, पठति। वसति, वसति। खादति, खादति। पिबति, पिबति। हसति, हसति। रामः वनं गच्छति, गच्छति, गच्छति। गच्छति। नमति, नमति, नमति। एतेषां तत्र किमपि किमपि भवति। रुग्णः, रुग्णः अग्रे अस्ति, किमपि किमपि मध्ये योजयित्वा पश्चात् विद्यालयं, रुग्णः औषधालयं गच्छति। वैद्यः आपणं गच्छति अथवा कुत्रचित् गच्छति। शिक्षकः विद्यालयं गच्छति। छात्रः पठति। आचार्यः वसति अथवा पठति अथवा बालकः नमति। रामः हसति। किमपि किमपि योजयित्वा एषः अग्रे अस्ति, एषः बालकः अस्ति। एकैकं वाक्यं वदन्तु स्वयं विचार्य। एतत् सर्वं विचार्य एकैकं वाक्यं कोऽपि वदतु। आगच्छतु। अत्र दीक्षित अधिकारी। आगच्छतु। बालकः आगच्छतु शीघ्रं। दीक्षित अधिकारी। नमो नमः। अहं गुरुप्रसादः। भवान् कः? अहं दीक्षितः। उत्तमं। मम नाम गुरुप्रसादः। भवतः नाम किम्? मम नाम दीक्षितः। उत्तमं। भवतः गृहं कुत्र? स्वनिरलवासेन, परन्तु पृच्छामि, वदतु। मम गृहं प्रथमप्रदेश पांचतरमण्डलान्तर्गत जोर्पहरी ग्रामः अस्ति। एवं वा? सम्यक् सम्यक्, समीचीनम्। अग्रे वाक्यत्रयं वदतु। 3 1 2 3 वाक्यत्रयं वदतु अत्र योजयित्वा। रामः अस्ति, बालकः पठति, आचार्यः वसति। अस्तु, उत्तमम्। स, एष समीपे, स दूरे। अत्र मया किमपि किमपि अन्यत् कृतम् आसीत्। अद्य तत्र सुरक्षा न जाता। सर्वं समाप्तं, सर्वं मध्ये एव गतम्। अतः अत्र समीचीनतया चित्रपटलस्य व्यवस्था मया न दर्श्यते। अस्तु, पूर्वतन एषः आसीत् अवशिष्टः। एषः शालग्रामः। एषः शालग्रामः। वदतु, एषः कः? एषः शालग्रामः। उत्तमम्। एषः भानुभक्तः। एषः कः? एषः भानुभक्तः। उत्तमम्। एषः शङ्कराचार्यः। एषः कः? एषः शङ्कराचार्यः। शङ्कराचार्यः। एषः शङ्कराचार्यः। एषः घटः। एषः कः?
एषा घटः एषः घटः उच्चारणम् एषः घटः एषः गोलदीपः एषः कः वदतु एषः गोलदीपः कोऽपि वदतु एषः गोलदीपः उत्तमम् उत्तमम् एषः दन्तकूर्चः दन्तकूर्चः एषः कः ढकाल भवान् वदतु वदतु ढकाल एषः दन्तकूर्चः एषः कः एषः दन्तकूर्चः दन्तकूर्चः एषः दन्तकूर्चः एषः चषकः एषः कः एषः चषकः चषकः अति उत्तमम् वदन्तु भवन्तः अपि मनसा सबैले उच्चारण गर्न मिल्दैन होला एषः चषकः उत्तमम् एषः चषकः एषः चमसा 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 इमान अधिकारी भवान् वदतु एषः कः चमसः चमसा एषः चमसः एषः दर्पणः एषः दर्पणः दर्पणः अस्तु दर्पणः एषः दर्पणः एषः एषः समीपे अस्ति एषः कंसः पानपात्रं कंसस्त्री पानपात्रं कंसः कचौरा पानपात्रं किमपि भवति एषः चषकः घटः सः घटः स घटः सः कः स घटः स एषः शङ्कराचार्यः वदतु सः शङ्कराचार्य सः कः स शङ्कराचार्यः उत्तमं वदतु समीपे एषः किं सञ्जातं भो सम्यक् रूपेण दृष्टमस्ति नहीं स्क्रीन शेयर मैले किञ्चित् अहं नेपाली भाषायां वक्तुम् इच्छामि गुरवः अस्तु स्क्रिन सेयर हजुरले बन्द गर्नुभएको होइन र अस्तु ए अस्तु उत्तमम् हामी कोर्सबाट कसैले यदि स्क्रिन सेयर अथवा कुनै पनि सेटिङमा त्यो नगर्नु होला बिचमा यो प्राविधिक पक्ष हो प्राविधिक पक्षमा गडबडी हुन सक्छ आम गुरव अग्रे गम्यतां उत्तमम् एषा सूचना अपेक्षिता एषः शालग्रामः दूरे अस्ति सः शालग्रामः सः कः सः शालग्रामः अत्रैव यदि शिला अस्ति चेत् सा इति भवति चिन्ता मास्तु सा शालग्रामः अस्तु एषा विन्ध्यवासिनी एषा का समीपे अस्ति एषा विन्ध्यवासिनी अत्र मया एषा गुह्यकाली इति व्यवस्था कृता आसीत् अत्र नास्ति तत् सर्वं नष्टं गतं परिश्रमः व्यर्थं गतः अस्तु एषा विन्ध्यवासिनी एषा का एषा विन्ध्यवासिनी अस्तु इतः परं दूरे अस्ति दूरे तारा सा विन्ध्यवासिनी सा विन्ध्यवासिनी सा सरस्वती सा रमा अस्तु अस्तु एषा नारायणी इदानीं नारायणी इत्येव वदामि एषा का एषा नारायणी सा त्रिशूली एषा नारायणी सा त्रिशूली उत्तमम् एतत् मन्दिरं मुक्तिनाथ मन्दिरं परन्तु मया पशुपतिनाथस्य मन्दिरं स्थापितम् आसीत् चिन्ता मास्तु तत् मन्दिरं एषः समीपे अस्ति एषः बालकः एषः कृषकः एषः स एतत् योजयित्वा इतः परं एकैकः किमपि उत्थाय वाक्यं वदतु एषः छात्रः अहं छात्रः अहं शिक्षकः अहं गृहस्थः अहं कृषकः इति किमपि एकैकः कोऽपि आगच्छतु त्रिलोचन महाभागा भवान् आगच्छतु एवं वदतु नमो नमः गुरुदेव नमो नमः मम नाम गुरुप्रसादः भवतः नाम किम् मम नाम त्रिलोचनः अस्तु क्षम्यतां मम नामः इति न मम नाम त्रिलोचनः पुनः भवतः नाम किम् मम नाम त्रिलोचनः एवं
समिता पाठैव न मम नाम त्रिलोचनः पुनः उच्यताम् मम नामः त्रिलोचनः पुनः उच्यताम् मम नाम त्रिलोचनः मम नाम त्रिलोचनः उत्तमम् विसर्गः न आवश्यकः अतः अहं गुरुप्रसादः भवान् कः अहं छात्रः अहं त्रिलोचन एवमेव अहं त्रिलोचन इत्येवं वदतु वदतु अहं त्रिलोचनः उत्तमम् अहं शिक्षकः भवान् कः अहं छात्रः उत्तमम् अहं रुग्णः म रोगी भए है अहं रुग्णः भवान् चिकित्सकः अहं रुग्णः भवान् कः अहं चिकित्सकः उत्तमम् अहं यात्री यात्रां करोमि कश्चन यानं चालयति चालकः अहं यात्री भवान् कः अहं वैद्यः अस्तु चालकः किमपि अस्तु चिन्ता मास्तु कापि महिला आगच्छतु धन्यवादाः भवते कोऽपि आगच्छतु कापि आगच्छतु इंदिरा बेल्वासे इंदिरा बेल्वासे भवती आगच्छतु भवती आगच्छतु नमो नमः गुरुदेव नमो नमः अहं गुरुप्रसादः भवती का अहम् इंदिरा उत्तमं तत्र विसर्गः मास्तु एवं वा आम् तत्र विसर्गः मास्तु अहम् इन्दिरा एतावदेव इन्दिराः इति न अहम् इंदिरा उत्तमम् अहम् इन्दिरा मम नाम गुरुप्रसादः भवत्याः नाम किं वदतु मम नाम इंदिरा उत्तमम् अहं छात्रः भवती का अहं छात्रा उत्तमम् अहं शिक्षकः भवती का अहं शिक्षिका उत्तमम् अहं गृहस्थः भवती का अहं गृहस्था उत्तमम् अहं कृषकः भवती का अहं कृषिका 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 कृषकः कृषिका कृषिका उत्तमम् अहं वैद्यः भवती का अहं वैद्य उत्तमम् अहं रुग्णः भवती का अहं रुग्णा नहीं भो अहं स्वस्थः भवती का अहं स्वस्था उत्तमं भवती स्वस्था अस्ति सर्वे स्वस्थाः सर्वाः स्वस्थाः भवन्तु अस्तु उत्तमं धन्यवादः धन्यवादः अस्तु इतः परं भवतः भवत्याः एतद् ज्ञातं स दूरे अस्ति एषा समीपे अस्ति एतद् ज्ञातं परन्तु एषा सा एषा एषा सरस्वती समीपे एषा दूरे सा सरस्वती एषा सा समीपे अस्ति चेत् तत्र स्क्रीन शेयर मया अस्तु समीपे अस्ति एषा सरस्वती दूरे अस्ति सा सरस्वती अस्तु एषा पुस्तिका दूरे अस्ति वदतु सा पुस्तिका अस्तु एषा अंकनी एषा का अस्ति वदतु विवासा ढकाल भवती वदतु एषा अंकनी वदतु भवती एषा अंकनी वदतु एषः इति न विसर्ग नः एषा अंकनी वदतु उत्तमं वदतु नहीं सा दूरे अस्ति ताडा सा वदतु उत्तमं सा अंकनी ताडा च
टाढा भएपछि सा सा। एसा माला, एसाका कोऽपि वदतु। आम् आम् विभाषा एव अत्र अस्ति। एषः माला। एसा त्यहाँ विसर्ग छ। एसा माला टाढा छ के भन्ने? सा माला। सा माला। एसा सा वदतु लेखनी। एषा लेखनी इति वदति। उत्तमं। दूरे सा लेखनी। उत्तमम्। मापिका, मापिका जानाति वा? मापिका मापनं करोति मापिका। एषा वदतु पूर्णं वाक्यम्। एषा मापिका। दूरे सा मापिका। सा मापिका। अस्तु। एषा कुञ्जिका, कुञ्जिका। एषा कुञ्जिका वदतु। एषा कुञ्जिका। सा कुञ्जिका। लम्बिका, लम्बिका। एषा लम्बिका अस्ति। एषः लम्बिका। सा लम्बिका। उत्तमम्। एषा स्थालिका। एषा थालिका। सा थालिका। स्थालिका, स्थालिका। अस्तु। स्थाली शब्दस्य उच्चारणं शोभनं, परन्तु स्थाली शब्दस्य स्थाल्यां किञ्चित् काठिन्यं भवति चेत् स्थालिका इत्युक्ते सति शोभनं भवति इति विचार्य स्थालिका इत्यस्य प्रयोगः प्रायः भवति। अस्तु। एषा स्थालिका। एषा सा। धन्यवादः। अन्यः कोऽपि आगच्छतु अथवा गुरवः। ओम्। एकां सूचनां कथयामि अहम्। अस्तु। अब हजुरहरूको सबैको स्क्रिनमा एउटा पुल्स भन्ने आउँछ, जसमा यो आजको कक्षाको विषयमा हजुरहरूको मूल्याङ्कन लेखिएको हुन्छ। त्यो सबै हजुरको स्क्रिनमा आएको मूल्याङ्कन फर्मलाई हजुरले भरेर त्यही सबमिट गर्ने अप्सन हुन्छ, त्यसलाई भरिदिनु होला। धन्यवाद। अग्रे गर्नुहोस्। अस्तु। इतः परं संस्कृते सामान्य रूपेण किञ्चिदेव विचारणीयम्। एषः, एषा, एतत्। एष केचन शब्दः एष ज्ञानं नास्ति चेत् चिन्ता मास्तु, शनै शनै आगच्छति, परन्तु एष, एषा, एतत् समीपे, स, सा, तत् दूरे। अस्तु। एतत् उपनेत्रम्। एतत् उपनेत्रम्। एतत् किम्? एतत् उपनेत्रम्। दूरे अस्ति, किं वक्तव्यम्? तत् उपनेत्रम्। तत् उपनेत्रम्। उत्तमं। तत् उपनेत्रम्। एतत् तिलकम्। राजन् पौडेल् भवान् वदतु। एतत् सर्वं मया अत्र स्क्रीन् पटले सर्वं साधितम् आसीत्, परन्तु अत्र प्राविधिक त्रुटिवशात् व्यवधानवशात् सर्वं गतम्। एतत् तिलकम्। एतत् तिलकम्। दूरे अस्ति। तत् तिलकम्। तत् तिलकम्। एतत् फलम्। अत्र अस्ति भो। एतत् आम्रफलम्। एतत् आम्रफलम्। आम्रफलम्। दूरे अस्ति, किं वक्तव्यम्? तत् आम्रफलम्। उत्तमं। तत् आम्रफलम्। एतत् फेनकम्। फेनकम्। दूरे फेनकम्। तत् फेनकम्। एतत् दन्तफेनकम्। एतत् दन्तफेनकम्। अत्र दन्तकूर्चः दन्तफेनकं। दूरे तत् फेनकम्। एतत् तत् कति तीनटा कुरा, तीन दुनी छवटा भयो नि त। एष, स, एषा, सा, एतत् तत्। अस्तु। केचन शब्दा एतत् तत् इति वक्तव्यम्। केचन शब्दानां, केषाञ्चन शब्दानां कृते एषा सा स्त्रीलिङ्गे प्राय, केषाञ्चन शब्दानां कृते एष स एतेषां प्रयोगः भवति। एवमेव परिचयक्रमे एतेषाम् उपयोगः इत्थं भवति। इतः परं
एतेषां पुनः अभ्यासं कुर्मः। एष नारायणः, एषः कः, एषः नारायणः, सः कः, स नारायणः, एषा गीता, एषा का, एषा गीता, सा का, सा गीता अथवा सरस्वती। एतत् पुस्तकं समीपे अस्ति, एतत् पुस्तकम्। एतत् किम्? एतत् पुस्तकम्। एतत् पुस्तकं। कोऽपि वदतु, पृच्छतु। मिन्द्रा सुवेदी। नमो नमः गुरु। नमो नमः। मणिराज सुवेदी। मणिराज सुवेदी महोदय, अस्तु, नमो नमः। पृच्छतु। एतत् किम्? आम्रफल। एतत् नहीं, तत् दूरे अस्ति, दूरे, टाडा, दूरे, तत् आम्रफलम्। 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 अस्तु, एतत् तत्। एतत् तत्। उत्तमम्। एतत् समीपे अस्ति, तत् दूरे अस्ति। दूरे अस्ति। एतत् पुस्तकम्। एतत् पुस्तकम् दूरे अस्ति, तत् पुस्तकम्। तत् पुस्तकम्। एतत् तत्। एवं परिचयस्य क्रमः अस्ति। परिचयस्य क्रमे एषः कः इति अहं पृच्छामि। एषः कः? कोऽपि वदतु, जानाति वा? बिन्दु महोदय भवती वदतु। बिन्दु महोदय कृपया आगच्छतु। एषः पुस्तकः। नहीं नहीं, अत्र अहं पृच्छामि दर्शयित्वा। एषः कः? न जानाति वा? एषः लक्ष्मीप्रसादः। उत्तमं। लक्ष्मीप्रसाद देवकोटा महाकवि। अस्तु। एषः कः? एषः लक्ष्मीप्रसाद देवकोटा। उत्तमम् उत्तमम्। पृच्छतु। सा नहीं, स शिव। अस्तु, पुरुष। चिन्ता मास्तु, शङ्कराचार्य। सः आचार्य। स शङ्कराचार्य। तर्हि जानाति वा एषा का? क्लियरै देखे छैन। एषा झमक कुमारी घिमिरे। एवं, एषा का? एषा झमक कुमारी घिमिरे अस्ति। पृच्छतु। स झमक कुमारी घिमिरे। सा झमक कुमारी घिमिरे। पृच्छतु। के भन्ने यसलाई? सोध्नु। एषः क? प्रश्नं पृच्छतु भवती। प्रश्न सोध्नु। एषः कि? कः? एषः क? एषः कः? एषः कः अस्ति? भानुभक्तः। एषः भानुभक्तः। अस्तु, एषः भानुभक्तः। हजुर। अब अस्तु, समय अतिक्रान्तः वा? आम्, समयः 5 निमेष यावत् समयः अवशिष्टः। अस्तु अस्तु अस्तु। तर्हि एतेषां प्रयोगं कुर्मः। परिचयस्य आदानप्रदानं परस्परं कुर्वन्तु। एषः भवान् कः, एषः कः इति। एषः छात्रः, सः छात्रः। भवती का? अहं शिक्षिका। अहं शिक्षिका अथवा भवती। अहं पृच्छामि, भवत्याः नाम किं? वदतु। मम नाम बिन्दु। उत्तमम्। एषस्तु पुरुषः अस्ति गुरव। भवती। मम नाम बिन्दु। अस्तु, चिन्ता मास्तु। भवान् कः? अहं। बिन्दु महोदय भवती वदतु। अहं। अहं जीवनः। एवम् एवम् एवम्। एषा अत्र शिक्षिका। अस्तु, चिन्ता मास्तु। का अस्ति? प्रयोगं कुर्वन्तु परस्परं। भवन्तः संवादं कुर्वन्तु। दुईटालाई अनम्युट गर्न मिल्छ? कोऽपि द्वौ संवादं कुरुत। अत्र खुबीराम आचार्य एवम् अन्य खुबीराम आचार्य एवं गौरव पोखरेल। परस्परं संवादं कुर्वन्तु।
परिचयस्य आदान प्रदानम सोध्ने अनि भन्ने फेरि सोध्ने फेरि उसले भन्ने। एकजनाले प्रश्न गर्नुहोस्, एकजनाले उत्तर दिनुहोस्। अहम छात्र भवान् का? उत्तम उत्तम। मम नाम मम नाम गौरव प्रेल अस्ति, भवतः नाम किम्? मम नाम खुबिरामः। उत्तमम्। अन्यत् किमपि? किमपि पृच्छतु। एषः का? एषः भवतः अग्रे सङ्कणकम् अस्ति इति एषः सङ्कणकः। किमपि किमपि वदतु। एषः सङ्कणकः। सङ्गणकः अस्तु अस्तु। एतेषाम् अहं पृच्छतु। अहं मनुष्यः, भवान् कः? अहं बालकः, भवान् कः? अहं वैद्यः, भवान् कः? अहं मनुष्य, भवान् कः? अहं बालकः। अहं कुमार, भवान् कः? अस्तु। अहं छात्रः। अहं युवकः, ग्रामीणः। अहं नेपालदेशीय। अस्तु, चिन्ता मास्तु। अग्रे अहं शिक्षकः, अहं विद्यालये अध्यापनं करोमि। ठीक छ, धन्यवादः। अहं शिक्षकः, अहं विद्यालये पाठनं करोमि, अध्यापनं करोमि। अहं कृषकः, अहं कृषिकार्यं करोमि। अहं गृहस्थः, अहं गृहकार्यं करोमि। अहं वैद्यः, अहं औषधालये उपचारकार्यं करोमि। अलिअलि थप्न पाइन्छ अब। अहं छात्रः, अहं विद्यालये पठामि। यति वाक्यहरू बनाउन सकिन्छ। कोऽपि वदतु। अत्र सुनिल पौडेल महाभागा, भवान् वदतु। सुनिल पौडेल। आम गुरुदेव। वदतु। अहं छात्र अस्मि। अहं विद्यालये पठामि। अहं विद्यालयं पठामि। विद्यालये अथवा विद्यालये पठामि। अस्तु अस्तु, चिन्ता मास्तु। अहं नरः अस्मि। अन्यत् किमपि? अहं अद्य समये पठामि। अद्य पठामि। अस्तु। मम गृहम्, इतः परं मम गृहम्। अत्र गण्डकी प्रदेशः लिखितं, शृण्वन्तु। धन्यवादः। शृण्वन्तु। मम गृहं नेपालदेशे। एउटा तरिका है। अब अर्को तरिका फेरि पछि भनौँला। मम गृहं नेपालदेशे। अब एकार लाउनु पर्यो। नेपालदेशे, नेपालदेशे। अत्र हस्तः अस्ति, हस्ते, हातमा हस्ते, हस्ते पुस्तकम् अस्ति। हस्ते दण्डः अस्ति। किं भो? हस्ते दण्डः अस्ति। दण्डः अस्ति, दण्डः। दण्डः कुत्र अस्ति? दण्डः हस्ते अस्ति। हस्ते, हस्ते। धनं स्यूते अस्ति। धनं स्यूते अस्ति। स्यूते धनं। धनं कुत्र अस्ति? धनं स्यूते अस्ति। स्यूते, स्यूते अस्ति। स्यूते। तिलकं ललाटे अस्ति। ललाटे तिलकम् अस्ति। मुखे दन्तः अस्ति। नेपालदेशे, मम गृहं नेपालदेशे बागमती प्रदेशे चित्रवन। यहाँ चित्रवन भन्छौँ हामी। सबै ठाउँमा नाम फेर्नु पर्दैन संस्कृतको। काष्ठमण्डप, चित्रवन कहीँ कहीँ हुन्छ, तर कास्की, पर्वत, स्याङ्जा यिनीहरूको हुँदैन। कदाचित कुत्रचित नाम्ना परिवर्तनमपि भवति। चित्रवन जनपदे भरतपुर महानगरे अस्ति। किं किम् अस्ति? मम गृहं नेपालदेशे बागमती प्रदेशे चित्रवन जनपदे
भरतपुर महानगरे अस्ति। मम गृहं कुत्र कुत्र अस्ति? मम गृहं नेपाल देशे, बागमती प्रदेशे, काष्ठमण्डप जनपदे। यहाँ जसले मन लाग्यो त्यही नयाँ नयाँ शब्द ल्याउँदा पनि गाह्रो हुन्छ। मण्डलम इत्यस्य प्रायः नेपाल देशे प्रचलनं न आसीत्। मण्डले मण्डले इति वदन्ति स्म तिरस्कार रूपेण। अतः वयं जनपद इति जिल्ला इत्यस्य कृते जनपदं जनपद जनपदे अनि तदनन्तरं ग्रामे अथवा महानगरे अथवा नगरे उपनगरे किमपि अमुक स्थाने अस्ति। मम गृहं नेपाल देशे, सबैले विचार गर्नु है, मम भन्नु। नेपाल देशे, बागमती प्रदेशे, चित्रवन जनपदे, देवघट्ट भरतपुर नगरे, भरतपुर महानगरे, देवघट्ट स्थाने अस्ति। कति? मम गृहं नेपाल देशे, बागमती प्रदेशे, चित्रवन जनपदे, भरतपुर महानगरे, देवघट्ट स्थाने अस्ति। कोऽपि वदति पञ्च मम गृहं वदतु। कोऽपि का आगच्छति? आगच्छतु। अत्र कृतिका भुर्तेल महोदया भवती वदतु। आगच्छतु भवती। कृतिका भुर्तेल, अनम्यूट विधीयताम्, अनम्यूट गर्नु होला। वदतु। नमो नमः। नमो नमः। किञ्चित् स्वरः उच्चै। मम नाम गुरुप्रसादः। भवत्याः नाम किम्? मम नाम, किञ्चित् स्वरः उच्चै। मम नाम कृत्तिका अस्ति। अस्तु। मम गृहं नेपाल देशे, क्रमशः वदतु, हात यस्तो गरेर इत्थम्। मम गृहं नेपाल देशे, बागमती प्रदेशे, चित्रवन जनपदे, भरतपुर महानगरे, देवघट्ट स्थाने अस्ति। भवत्याः गृहं कुत्र अस्ति वदतु। मम गृहं मम गृहं काष्ठमण्डप काष्ठमण्डप जनपदे, काष्ठमण्डप महानगरे एकमेव। अस्तु, अग्रे। अमुक स्थाने, डड स्थाने। अस्ति। किमपि वदतु, किमपि। अस्तु, धन्यवादाः। परिचयस्य अन्यः प्रकारः, अर्को तरिका। मम गृहं नेपाल देशस्य, अस्तु, नेपाल देशस्य काष्ठमण्डप जनपदस्य बागमती प्रदेशस्य गौशाला स्थाने अस्ति। एवम् अपि परिचयः भवति। समयः स्वल्पः अस्ति इत्युक्ते सति मम पिता शिक्षकः अस्ति, मम माता शिक्षिका अस्ति अथवा कार्यालये कार्यं करोति, मम पतिः कर्मचारी अस्ति अथवा मम पत्नी गृहिणी अस्ति, मम अग्रजः छात्रः अस्ति, मम अग्रजा गृहकार्यं करोति, किमपि किमपि। मम पुत्रः मम पुत्री एवं अभ्यासं कुर्वन्तु। एवं वा? समयः समाप्तः वा? महोदयः आगन्तः सन्ति, ते श्रोतुं वाञ्छन्ति किञ्चित्। ते तत्र संयोजने सन्ति। क्षणं किञ्चित्। अद्य ज्येष्ठमासः वा? कोऽपि वदतु, कोऽपि वदतु। अद्य ज्येष्ठमासः वा? आम्, ज्येष्ठमासः। न ज्येष्ठमासः, न आषाढमासः। एवं एवं सत्यम्। अद्य आषाढमास। स्वागत छ हाम्रा आजका प्रमुख अतिथि वैकुण्ठ प्रसाद अर्यालज्यू महानिर्देशकज्यूलाई म यस कार्यक्रममा स्वागत गर्छु। र केही चाहिँ 2-4 वाक्यहरू हजुरले चाहिँ एकछिन प्रशिक्षण गरौँ, उहाँलाई यसो
अनुमान पनि हुन्छ बोल्न। आम न आम इत्युक्ते स्वीकार आम अहम शिक्षकः वा आम भवान् शिक्षकः उत्तमं भवान् चौरः वा न अहम न चौरः न चौरः अहम मनुष्यः वा आम भवान् मनुष्यः उत्तमं एषः बालकः वा आम एषः बालकः एषः श्रीकृष्णः वा न एषः न श्रीकृष्णः एषः न श्रीकृष्णः घटे जलम् अस्ति वा न घटे जलं नास्ति वदतु नास्ति नास्ति स्यूते धनम् अस्ति वा आम स्यूते धनम् अस्ति मुखे दन्तः अस्ति वा आम मुखे दन्तः अस्ति हस्ते अङ्गुलीयकम् अस्ति वा आम हस्ते अङ्गुलीयकम् अस्ति अस्ति उत्तमम् क्षुरयन्त्रे क्षुरपत्रम् अस्ति क्षुरपत्रम् अस्ति धनम् अस्ति नास्ति अस्ति नास्ति एतेषां प्रयोगः सर्वदा बहुषु स्थलेषु भवति अतः आम अस्ति न इति एतेषाम् अपि प्रयोगः भवतु शिष्टाचारवाक्यानि प्रातः काले वयं किं ब्रूमः वदतु कोऽपि वदतु प्रातः काले वयम् उत्तिष्ठामः शिष्टाचारवाक्यम् एकं वदामः अत्र दृष्ट्वा प्रातः काले सुप्रभातं सायंकाले शुभसन्ध्या रात्रिकाले शुभरात्रि यात्रा समये शुभास्ते सन्तु पन्थानः शुभास्ते सन्तु पन्थानः हलो हरि ओम हलो इति स्थाने हरि ओम इति वदामः हरि ओम यथा कदाचित् सम्भाषणं भवति फोन द्वारा हरि ओम नवराज महोदयः एवं रीत्या बाय बाय इति वदन्ति जनाः बाय बाय तथा न राम राम इति वदन्तु सॉरी इति न वदन्तु सॉरी इति स्थाने किं वदन्तु क्षम्यताम् अस्तु यदि अहं किमपि कृतवान् अहं क्षम्यताम् इति वदामि चेत् भवान् किं वदति चिन्ता मास्तु क्षम्यताम् इत्युक्ते चिन्ता मास्तु किं भो समयः गतः वा के हो समय गयो कि क्या किं भो उच्चारणं कुर्वन्तु किं भो इदानीं 250 जनाः सन्ति वा किं भो एवं वा अद्य देवघट्टे महान् जलप्रवाहः अस्ति एवं वा आम् एवं वा एतेषाम् अव्ययपदानाम् अथवा भावद्योतकपदानां प्रयोगेन संस्कृत संभाषणे माधुर्यमपि आगच्छति सरलता अपि भवति अस्तु सत्यम् अद्य अहं सम्यक् पाठयितुं समर्थः न अभवम् सत्यं न अवश्यमेव अथवा सम्यक् किमपि पुनर्मिलामः अस्तु तर्हि पुनर्मिलामः धन्यवादाः एतेषां शब्दानां प्रयोगः मध्ये मध्ये आगच्छति इतः परं संख्याया अभ्यासं कुर्मः अहं वदामि एकम् उच्चारणं कुर्वन्तु एकम् द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश अस्तु इतः परम् एकं गीतं गायामः अहं वदामि भवन्तः अपि वदन्तु एकं द्वे वदन्तु सर्वे एकं द्वे वदन्तु सर्वे
त्रीणि चत्वारि आनय बारी त्रीणि चत्वारि आनय बारी पञ्च षट् कराभ्यां फट् पञ्च षट् कराभ्यां फट् कराभ्यां फट् इत्युक्ते षट् तत्र सप्त अष्ट संस्कृत निष्ठ सप्त अष्ट संस्कृत संस्कृतनिष्ठ निष्ठ नव दश गृहं प्रविश नव दश गृहं प्रविश कार्यक्रमस्य अन्ते उपान्ते अहम् एकं विषयम् उपस्थापयामि। अस्माकं संस्कृत सम्भाषणस्य प्रयोगपक्षः इदानीं भाषाभ्यासे चत्वारः विषयाः आयान्ति, चत्वारि सोपानानि भवन्ति। एकं लेखनं भवति, अन्यत् पठनम् अपि भवति, अन्यत् भाषणं भवति, अन्यत् श्रवणं भवति। तत्र नियमः भवति, बालकः पूर्वं श्रवणं करोति, तत्पश्चात् भाषणं करोति, तत्पश्चात् पठनं करोति, तत्पश्चात् लेखनं भवति। एषः क्रमः अस्ति। शनैः शनैः अधोमार्गतः उपरि शनैः शनैः गमनम् आवश्यकम्। परन्तु वयं किं कुर्मः? सर्वप्रथमं विद्यालयं गच्छामः, विद्यालये गुरु लेखयति, लेखनं करणीयमिति स न जानाति, पठनं न कृतं, भाषणं न कृतं, श्रवणं तु न कृतं। गुरुः अपि संस्कृतं न वदति, शिष्यः अपि संस्कृतं न वदति, संस्कृत सम्भाषणं न श्रुतं। कोऽपि श्रुतवान् वा? अद्य सौभाग्यस्य विषयः, अद्य जयतु संस्कृतम् इति कार्यक्रमस्य सञ्चालनं, कार्यक्रमे प्रायः भाषणमपि संस्कृतेन कृतम् इति जयतु संस्कृतं संस्थाया अभियानस्य साफल्यम् अस्ति। पूर्वं श्रवणम् आवश्यकम्, अतः श्रवणं कुर्वन्तु। छात्रः न जानाति, प्रशिक्षार्थी न जानाति इति कृत्वा शिक्षकः अन्यभाषायां पाठयति चेत् कदापि भाषाया ज्ञानं न भवति। अतः शिक्षकः बहु वदतु, तथा वदतु यत् यः भावः आगच्छति तस्य अभिव्यक्तिः भवतु। संस्कृत शब्द निर्माणम् इति न, निर्माणार्थं गमनं न, वाक्य निर्माणं कुर्मः इति न। निर्माणेन कोऽपि न भवति। भाषाया कार्यं नवीन वाक्य निर्माणं न, किन्तु भावस्य अभिव्यक्ति। मम कृते यत् आवश्यकं तस्य अभिव्यक्ति। इदानीम् औषधम् आवश्यकम्, इदानीं जलम् आवश्यकम्, इदानीं दन्तकुर्चः कुत्र अस्ति, मम प्रोञ्छनी कुत्र अस्ति, प्रोञ्छनी कुत्र अस्ति, शिरस्त्रं नास्ति, माला कुत्र अस्ति, मम कृते लम्बिका कुत्र अस्ति, पुस्तिका कुत्र अस्ति, उपनेत्रम् आवश्यकं, मम भोजनम् आवश्यकं, जलम् आवश्यकं, यत् आवश्यकं तदेव वदतु। अद्य बहु वर्षा अस्ति, अद्य जलं बहु आगच्छति, नदी तटे जलं पूर्णम् अस्ति। एवं व्यवहारे यः आवश्यकः, ये शब्दः आवश्यकः, तेषामेव प्रयोगः भवतु। एवं रीत्या यदि भाषणं भवति तर्हि भाषाया जीवनं सुरक्षितं भवति। इदानीं भाषाया भाषिकत्वं सम्पादयामः। एतत् सर्वम् उक्त्वा अद्य कार्यक्रमे अस्माकं महानिर्देशकाः वैकुण्ठमहोदयाः अपि सम्प्राप्ताः सन्ति। तान् अपि अहं भूयो भूयः नमामि। तेषां संस्कृतं प्रति महती रुचिः अस्ति। तेषां संरक्षणे संस्कृत विद्यायाः पुनर्जागरणं भवेत्, गुरुकुलानां संरक्षणं भवेत्। एतत् सर्वम् उक्त्वा मम कार्यक्रमस्य उपसंहारम् इच्छामि। अन्तिमे अहम् एकम् अनुरोधवाक्यं वदामि। संस्कृतं वद, न तु संस्कृत विषये। संस्कृतम् अस्माकं पूर्वजानां भाषा, संस्कृते व्याकरणं महत्वपूर्णम् अस्ति, देवभाषा इयं भाषा इति कृत्वा संस्कृतस्य व्याख्यानं न आवश्यकं, परन्तु संस्कृतस्य सम्भाषणम् आवश्यकं। भाषिकत्वम् अस्माभिः सम्पादनीयम् इत्यपि अहम् अनुरुणामि। नीतिपद्यम् अन्ते वदामि। जानाति विविधा भाषा, जानाति विविधा कलाः, आत्मानं स न जानाति, यः न जानाति संस्कृतं। धन्यवादाः। नमो नमः। अस्तु, समापितम्। अग्रे नयताम्।
शिवराज महोदय न सन्ति किं ते? शिवराज महोदय कार्यक्रमः अग्रे नीयताम्। नो चेत् वयमपि भवन्तः अपि चालयन्तु। महानिर्देशक महोदयाः समुपस्थिताः सन्ति। तेषां समस्या अस्ति, तेन अहं इतः प्रशिक्षणं पूर्णम्। इतः परम् अतिथीनां तत्र स्वागतपूर्वकं सम्भाषणाय तत्र भवान् अनुरोधः करोतु, अनुरुणद्धु। धन्यवादान् अर्पयामि गुरुवरेभ्यः अस्य मनोहारिण्यः प्रभावपूर्णायाश्च कक्षायाः कृते। इतः परम् अहम् अस्याः कक्षायाः समीक्षणाय वाल्मीकिविद्यापीठस्य सहप्राध्यापकः संस्कृतस्य नेपाल्याश्च मूर्धन्या विद्वांसः सम्मान्यः गुरवः ध्रुवप्रसाद भट्टराय महाभागाः सादरम् अनुरुध्यन्ते। ध्रुवगुरवः सादरम् अनुरुध्यन्ते। एतेषाम् आगमनात् पूर्वम् अहम् इतः परं स्वपरश्व अपि यः प्रशिक्षकः अस्ति सः सम्बोधने किमपि समयं न यापयतु। अहं कदापि सम्बोधनं न करोमि। सम्बोधनं विना कोऽपि क्रुद्धः नास्ति इदानीं यावत्। अतः के अपि जनाः सम्बोधनाय समययापनं न कुर्वन्तु इति अहम् अनुरोधामि। प्रत्यक्षरूपेण विषयस्य उपस्थापनं कुर्वन्तु। अस्तु ध्रुव महोदयः, नमो नमः। ध्रुव भट्टराय महोदय स्वल्पैः शब्दैः स्वविचारं स्थापनीय। श्रूयते न वा? सम्यक् श्रूयते। धन्यवादाः। विदुषा विद्यावारिधिकेन गुरुप्रसाद सुवेदी महोदयेन अद्य यत् प्रशिक्षितं तस्य टिप्पणीकरणस्य कापि आवश्यकता नास्ति, परन्तु औपचारिकताया पूरणाय अहं किञ्चित् विवक्षु अस्मि। यत्र यत् प्रशिक्षणं प्रस्तुतं तत्र सर्वाधिकं महत्त्वपूर्णं वैशिष्ट्यं व्यावहारिकपक्ष अत्र दृष्टः। तत्र ध्वनीनाम् उच्चारणस्य मर्यादा सम्यक् पालिता। संस्कृतस्य गौरवं तस्य शुद्धरूपं च अत्र सम्यक् उपस्थापितम्। अहं मन्ये एतादृशेनैव प्रशिक्षणेन संस्कृतं भावी दिनेषु प्रतिग्रामं प्रतिजनं प्रतिमानसं च प्राप्स्यति इत्यत्र नास्ति कापि शङ्का। एवं रीत्या अस्माकं शरीरस्य अङ्गानि अपि सङ्केत्य यदि पाठ्यते तर्हि अस्मिन् प्रशिक्षणे अतिरिक्त प्रभावकारिता आगमिष्यति इति च मन्ये। तत् क्रमेण भविष्यति एव। स्वस्तनदिवसात् अस्य कार्यक्रमस्य सञ्चालनं इतोपि प्रभावकारितया व्यावहारिकरूपेण च भविष्यति इत्यपि विश्वसिमि। एतादृशेनैव प्रशिक्षणेन संस्कृतं आगामी दिनेषु लोकभाषा भविष्यति। यत् जयतु संस्कृतं संस्थया अपेक्षितं सततं प्रयतितं च वर्तते। एतदेव उक्त्वा
अस्य कार्यस्य कृते मह्यं यत् यो अवसर प्रदत्तः तस्य कृते जयतु संस्कृतं संस्थाया पदाधिकारिभ्यः धन्यवादं समर्प्य विरमामि। धन्यवादः। शुभरात्रि च। जयतु संस्कृतम्। धन्यवादाः गुरवः। इतः परम् अस्य कार्यक्रमस्य विशिष्टातिथयः शिक्षा तथा मानव संसाधन स्रोतो विकास केन्द्रस्य महानिर्देशकः वैकुंठ प्रसाद अरियाल महाभागाः स्वमन्तव्यं प्रकटयितुं सादरम् अनुरुध्यन्ते। किञ्चित् अहं विवक्षुरस्मि। अलिकति एकछिन उहाँले परिचय दिइसक्नु भएको छ वैकुण्ठ अर्याल सरको। उहाँ चाहिँ शिक्षा मन्त्रालयको वरिष्ठ अधिकारी हुनुहुन्छ र उहाँ चाहिँ गोर्खा निवासी हुन्छ। गोर्खाको अर्याल भन्ने बित्तिकै हामी नारायण प्रसाद अर्याल, शक्ति वल्लभ अर्याल, राधा वल्लभ अर्याल, उदयानन्द अर्याल यी सबै विद्वत परम्परालाई हामी एकैचोटि सम्झन्छौँ। त्यो विद्वत परम्परामा संस्कृतकै चाहिँ तर्फ मात्रै अध्ययन नगरे तापनि उहाँ चाहिँ जुन क्षेत्रमा उहाँले अध्ययन गर्नु भएको छ त्यो क्षेत्रमा उहाँ त्यो परम्परालाई, त्यो विद्युत परम्परा, वैदुष्य परम्परालाई उहाँले चाहिँ सम्मान गर्नुभएको छ र अहिले चाहिँ उहाँ विभागमा चाहिँ महानिर्देशक हुनुहुन्छ। उहाँ असाध्यै संस्कृतको प्रेमी, उहाँको पुर्खाले पनि संस्कृतको चाहिँ उत्थान गर्नुभएको। गोर्खामा रहेका यावत चाहिँ शिलापत्रहरूमा संस्कृत लेखिएका छन् र त्यो चाहिँ धेरै चाहिँ अर्यालहरूले नै लेखेका शिलाहरू गोर्खामा अनि नुवाकोटमा र चाहिँ हनुमान ढोका दरबारमा सहित अत्यन्त सुन्दर शिलापत्रहरू छन्। र त्यसकारण एउटा पुर्खाहरूको सम्पत्ति संरक्षणमा उहाँको ठुलो चाहिँ आस्था छ र मैले सुनेको छु उहाँ नै अहिले चाहिँ महानिर्देशक भएर रहँदाखेरि गुरुकुलहरूको लागि चाहिँ अधिकतम चाहिँ सहयोग कसरी हुन्छ भनेर लागिरहनु भएको छ र माध्यमिक स्तरका विद्यालयहरूलाई अलिकति चाहिँ सहयोग बढाउनु पर्यो भनेर पनि उहाँले प्रयत्न गरिरहनु भएको छ भन्ने सुनेको छु। यहाँको पालामा माध्यमिक स्तरको र अरू स्तरका पनि गुरुकुलहरूलाई उन्नतितर्फ लान चाहिँ ठोस कदम होस् र अहिले चाहिँ गुरुकुलहरूले अलिकति केही चाहिँ यो चाहिँ दरबन्दीहरू सहितको गुरुकुलले चाहेको जनशक्ति जे पाए त्यही जनशक्ति दिएर काम लाग्दैन। गुरुकुललाई एक नम्बरमा वेदको चाहिँ जनशक्ति चाहियो, वेद विषय शिक्षक, 2 नम्बरमा व्याकरणको शिक्षक चाहियो। त्यो किसिमतिर पनि हजुरको चाहिँ ध्यान गयो भनेदेखि यो चाहिँ मेचीदेखि महाकालीसम्म फैलिएका र हजारौं विद्यार्थीहरू पढिरहेका जुन क्षेत्र छ त्यसले चाहिँ ठुलो चाहिनेमा धन्य हुने थियो, आभारी चाहिँ हुने थियो र यो गुरुकुलमा पढ्ने विद्यार्थी आखिरी नेपालकै विद्यार्थी नेपालीहरू नै हुन् र नेपाल राष्ट्रले यिनीहरूमाथि लगानी गर्नुपर्छ। नेपाल राष्ट्रको परम्परागत सम्पत्तिमाथि राष्ट्रले संरक्षण पनि लगानी पनि गर्नुपर्छ भन्ने हाम्रो चाहिँ निवेदन पनि छ हजुरमा। हस्, मैले यति निवेदन टक्रेँ हजुरलाई। हस्, नमस्कार। हस्, धन्यवाद सबै गुरुहरूमा र यहाँ सहभागी रहनु भएको सम्पूर्ण गुरु, प्रशिक्षार्थी, प्रशिक्षक, प्रशिक्षार्थी सबैमा हार्दिक अभिवादन, नमस्कार। सर्वप्रथम त म क्षमा प्रार्थी छु, संस्कृतको सेसन छ तर म संस्कृतको विद्यार्थी भइन, त्यसैले थोरै मात्रै बुझ्छु। मैले जम्मा विद्यालयमा पढ्दाखेरि कक्षा 6 र 7 मा मात्रै संस्कृत पढेको थिएँ, त्यसैले अलिअलि मात्रै बुझ्छु। तर मलाई संस्कृत बडो आनन्द लाग्छ। लय हालेर जुन गुरुहरूले वाचन गरेका श्लोकहरू, त्यसको अर्थ नबुझे पनि त्यसले व्यक्त गर्ने जुन टोन ट्युनिङ छ, मलाई अत्यन्त रुचि लाग्छ संस्कृत विषय। यहाँ उपस्थित रहनुभएका आदरणीय सम्पूर्ण संस्कृत प्रेमी, प्रशिक्षण गर्ने गुरुहरू अनि संस्कृत प्रेमी सम्पूर्ण सहभागी मित्रहरू, वास्तवमा जयतु संस्कृतम 2007 साल, म गल्ती छैन भने ठिक छु होइन हजुर, 2004 सालमा जयतु संस्कृतको नामबाट प्रजातन्त्र प्राप्तिका लागि एउटा अहम भूमिका र भाषिक रूपबाट सचेतना फैलाउने अभियानमा रहनुभएको जयतुम संस्कृतम अहिलेको जुन अवस्थामा आइपुग्दा पनि संस्कृत भाषा र साहित्यको जगेर्ना गर्ने, यसको प्रशिक्षण गर्ने र योसँग सिक्ने र सिकाउने जमातहरूको क्रमशः बढोत्तरी गर्ने दिशामा जुन लाग्नु भएको छ र प्रादेशिक
स्तरको कार्यक्रमहरू 15 दिनका कार्यक्रमहरू सकेर आज बागमती प्रदेशको अन्तिम समापनको क्रममा आउनुभएको छ। म आयोजक सम्पूर्ण जयतु संस्कृतमा आबद्ध रहनुभएका सम्पूर्ण महानुभावहरूप्रति हार्दिक आभार व्यक्त गर्छु कि यति महत्त्वपूर्ण कार्यक्रम यसले हामीले अहिले हाम्रो चलन चल्ती प्रयोगको आम मान्छेहरूले प्रयोग गर्ने भाषा नेपाली भाषा भए पनि त्यसको जग त्यसको पुर्खा भनौँ या मातृभाषा भनौँ, त्यसको मातृभाषा एक किसिमले संस्कृत भाषा नै हो, त्यसमा दुई मत छैन, त्यसको जगेर्ना गर्नुपर्छ। हाम्रो वैदिक सनातन विगतदेखिको परम्परागत मूल्य मान्यताहरूको जगेर्ना गर्नुपर्छ भनेर जुन अभियान जुन प्रयास यहाँहरूले गर्नुभएको छ, म यहाँहरू सबैलाई विशेष आभार धन्यवाद ज्ञापन गर्न चाहन्छु। वास्तवमा नेपाली भाषा साहित्यको उद्गम थलो र नेपाली मात्रै होइन धेरै भाषाहरूको उद्गम थलो साहित्यिक आधार फाउन्डेसन चाहिँ संस्कृत भाषा हो। हामीले प्रयोग गर्ने अधिकांश शब्दहरूको उत्पत्ति स्थल हेऱ्यो भनेदेखि उत्पत्ति कहाँबाट हो भनेर भाषिक रूपबाट हामीले खोज्यौँ भने त्यसको धेरै भाषाहरूको चाहिँ हाम्रो उद्गम थलो चाहिँ संस्कृत भाषा नै रहेको हामी पाउँछौँ। त्यसको अलावा हामी कहाँ अहिले पनि जुन वैदिक सनातन धर्म प्रेमीहरूले आफ्नो दैनिक कर्मकाण्डीय कुराहरू गर्नुपर्ने कुराहरूका पुस्तकहरू सबै संस्कृत भाषामा नै प्रयोग भएको छन्। त्यति मात्र होइन, अघि नै यहाँहरूले भनिसक्नुभयो हाम्रा अधिकांश ऐतिहासिक दस्तावेजहरू चाहे इतिहास आदिमकालीनदेखिका विभिन्न इतिहाससँग सम्बद्ध अनि साहित्यिक रचनाहरू हाम्रा भए गरेका सम्पूर्ण मतलब घटनाक्रमहरूको त्यसलाई संस्कृतमा सुरक्षित गरेर राखिएको छ। पछाडि आएर क्रमशः अरू भाषाहरूमा रूपान्तरण हुन जाँदा गए तापनि त्यसको आधार भाषा भनेको चाहिँ संस्कृत नै हो। र वेद साहित्य, वेदलाई हामी जुन सबैभन्दा पुरानो ग्रन्थ पनि भन्छौँ र त्यसैको प्रयोगबाट विश्वका कतिपय देशहरू जुन संस्कृत भाषामा छ त्यसैको प्रयोगबाट कतिपय देशहरूले आफ्नो विकासलाई चरम उत्कर्षमा पुर्याएको अवस्थाहरू पनि छ भने त्यस्तो भाषा साहित्यको जगेर्ना गरेर त्यहाँ भएको केवल म चाहिँ के आग्रह गर्न चाहन्छु भने संस्कृतको श्लोक कण्ठ मात्र होइन, त्यसको दुईटा विषयवस्तुहरू छ मैले बुझेकोमा संस्कृतमा। एउटा हाम्रो मूल्य मान्यता नैतिकता इथिक्सहरूलाई जगेर्ना गर्ने, हाम्रो संस्कृति परम्परालाई जगेर्ना गर्ने, साहित्यलाई जगेर्ना गर्ने पाटो एकातिर छ भने अर्को संस्कृत भाषासँग विज्ञान आबद्ध छ। त्यसैले समग्र विकासलाई अगाडि लैजाने त्यसको धेरै ज्ञानका कुराहरू प्रविधिका कुराहरू जो आदिम कालमा प्रयोग भएको थियो अहिले हामी त्यसको कुराकानी गर्छौँ। ती कुराहरूको प्रयोग पहिले भइसकेको कुराहरू हामीलाई लिखित दस्तावेजहरूमा छन्। त्यसलाई व्यावहारिक प्रयोगमा ल्याउन सक्ने बनाउने भाषिक ज्ञान साहित्य कला र संस्कृतको विकासको अलावा त्यहाँ रहेको विज्ञानहरूलाई प्रयोगमा ल्याउनु र विकासलाई अगाडि बढाउने दिशामा संस्कृत भाषालाई अझ परिष्कृत र यसलाई अझ व्यवस्थित ढङ्गबाट प्रभावकारी ढङ्गबाट अगाडि बढाउनु पर्ने आवश्यकता देखिएको छ। यद्यपि पछिल्ला केही दशकहरूमा संस्कृतपछि सबैतिरबाट प्रहार भएको तपाईँ हामी कसैको सामु छिपेको छैन। यो वा त्यो नाममा होस् संस्कृत भाषामाथिको प्रहार भाषा आफूले केही गर्ने होइन, मान्छेले बोक्ने संस्कारले डिपेन्ड गर्ने कुरा हो। तर भाषामाथि दोष थुपारेर निश्चित वर्गको मात्रै भाषा हो भनेर त्यसप्रति जुन खालको प्रहार हुने गरेको छ त्यो तर्फ हामी सबै सचेत भएर त्यसको भाषिक जगेर्ना गर्ने, यसको विस्तार गर्ने र यसको संरक्षण गर्ने र यसको प्रयोगलाई सुनिश्चित गर्दै अगाडि बढाउने दिशामा तपाईँ हामी सबैले आफ्नो ठाउँबाट लाग्न आवश्यक देखिएको छ। यद्यपि विगतमा संस्कृत माध्यमिक विद्यालयका रूपबाट त्यस पछाडि गएर गुरुकुलहरू वेद विद्याश्रमहरू भनेर जुन खोलिएका छन् त्यो अहिले हामीले त्यसलाई धार्मिक प्रकृतिका विद्यालयहरूको रूपमा आबद्ध गर्दै रहेका छौँ। तर त्यतिमा मात्र होइन, त्यसलाई अझ परिष्कृत अझ व्यवस्थित बनाउनु पर्ने आवश्यकता देखिएको छ। विद्यालय शिक्षामा अहिले विभिन्न एउटा संस्कृत विद्यालय जो विगतमा संस्कृत विद्यालयको रूपबाट सरकारको सेवा सुविधा सहित सञ्चालन भएका विद्यालयहरू रहेका छन् भने त्यस पछाडि खोलेका वेद विद्याश्रमहरू विद्यापीठहरू गुरुकुलहरू आश्रमहरू त्यो चाहिँ आफ्नै स्रोत र साधनले सञ्चालन भइरहेको छ। थोरै मात्र मूल प्रवाहीकरण भएर राज्यको दृष्टि भर्खर पोजिटिभ मात्र पर्न लागेको हो कि भन्ने अवस्थामा देखिएको छ। यसमा तपाईँ हामी सबैजना यसमा सरिक हुन जरुरी छ। गुरुकुल आश्रम विकास जुन परिषद भनेर त्यस्ता विद्यालयहरूको जगेर्ना गर्ने गरी शिक्षा तथा मानव स्रोत विकास केन्द्र साबिकको शिक्षा विभाग मार्फत भएर एउटा समिति गठन भएर यसको उत्थानको रूपबाट क्रियाशील रहेको छ। यसको सक्रियतालाई अझ बढी अगाडि लैजानु पर्ने, त्यसमा यहाँसँग सरकार रहनुहुने सम्पूर्ण महानुभावहरूले अलि चासो व्यक्त गरिदिने
के भएको छ खोजी गरिदिने, हामी प्रशासनिक क्षेत्रमा काम गर्ने मान्छेहरूलाई समेत त्यसलाई घचघचाएर अपडेट गराउने र त्यसलाई अझ कसरी व्यवस्थित बनाउन सकिन्छ, त्यसका प्रकाशनहरू, त्यसका गतिविधिहरूलाई जोड्ने कुरामा अगाडि लाग्न आवश्यक छ भन्ने मैले ठानेको छु। यहाँहरूको सकारात्मक दबाब मतलब सहजीकरण सबैको भूमिका रहनेछ, हामीले त्यो पनि अपेक्षा राखेका छौँ। स्वभावैले अहिले के देखिँदो रहेछ भने अहिले हामी कहाँ 3 प्रकारका भाषाको अथवा धर्मसँग जोडिएको, यद्यपि संस्कृत हिन्दू धर्मसँग भन्ने पनि यो अरू धर्महरूमा पनि प्रकाशित कृतिहरू संस्कृत छन्, तर हामी कहाँ हिन्दू धर्मसँग जोडिएको छ भनेर लेबल लाउने गरिएको छ। यद्यपि हामीसँग अहिले 3 प्रकारका विविध मतलब परम्परागत विद्यालयहरू रहेको अवस्था छ। एउटा संस्कृत गुरुकुलहरू, वेद विद्याश्रमहरू छ। अर्को गुम्बा बिहारहरूको बुद्ध धर्मसँग नजिक रहेको त्यो गुम्बा बिहारहरूको अवस्था छ भने अर्को मुस्लिम धर्मसँग नजिक रहेको मदरसाहरू छ। हामीले अहिले के देखिरहेका छौँ भने मदरसाहरूकोमा केही अरेबियन कन्ट्रीहरूले त्यसमा पनि 2-3 थरी रहेछ, एक प्रकारको सहयोग गरेको, प्रत्यक्ष अप्रत्यक्ष सहयोग गरेर त्यसलाई अगाडि बढाउन प्रयास गरिरहेको। भलै मदरसा धेरै कमजोर पनि छन्, त्यो एकातिर देखिँदो रहेछ भने अर्को गुरुकुल के अरे गुम्बाहरूलाई विकास बढाउनलाई चाहिँ विभिन्न विशेष गरी टिबेटियन तर्फबाट र अमेरिकन सहयोगमा रहेर गुम्बाहरू, कुनै गुम्बाहरू चाहिँ अत्यन्त सम्पन्न भएर तपाईँ हाम्रो समेत पहुँच नपुग्ने गरी सञ्चालन भइरहेको अवस्थाहरू छ। भन्नुको मतलब त्यस्तामा केही चाहिँ यस्तो वर्गमा छ कि जसलाई स्रोतको अभाव छैन, मनज्ञ स्रोतहरू प्राप्त गरेर सञ्चालन भएको छ। तर विडम्बना हाम्रो वैदिक सनातन धर्मको प्रतिनिधित्व गर्ने, त्यो भाषाको प्रतिनिधित्व गर्ने, हामीले हाम्रा पुर्खाहरूले प्रयोग गरेको त्यसको प्रतिनिधित्व गर्ने संस्कृत विद्यालय गुरुकुल आश्रमहरूको अवस्था भने अत्यन्त दयनीय दर्दनाक अवस्थामा छ। यसलाई उत्थान गर्ने क्रममा सबैजनाको भूमिका, एकल प्रयास एकजना एउटा सरकारी निकायको एउटा कर्मचारीले मात्रै इफोर्ट्स देखाएर होइन, तर सबैले आफ्नो ठाउँबाट घचघच्याएर भोलिका दिनमा यसलाई आवश्यक स्रोत सुविधाको सुनिश्चितता सहित यसको पूर्वाधार विकास गर्ने र संस्कृत भाषालाई प्रविधिको प्रयोगसँग जोड्ने र त्यससँग जोडिएका सामग्रीको उपलब्धतालाई सहज बनाउने र गुरुकुल आश्रम मतलब संस्कृत विद्यापीठहरूलाई, वेद विद्याश्रमहरूलाई अझ परिष्कृत व्यवस्थित ढङ्गबाट सञ्चालन गरेर दैनिक व्यवहारिक जीवनसँग आबद्ध गराएर भाषाको विकास, साहित्य, संस्कृतको जगेर्ना गर्ने र विज्ञानसँग आबद्ध रहेर त्यसका सकारात्मक कुराहरूलाई प्रयोगमा ल्याउने दिशामा तपाईँ हामी सबै आफ्नो ठाउँबाट लाग्नुपर्नेछ। र अहिले म शिक्षा तथा मानव स्रोत विकास केन्द्रको महानिर्देशकको हैसियतले संस्कृत विद्यालयहरू, गुरुकुल आश्रमहरूको जगेर्ना र यसको विकास गर्ने दिशामा तपाईँहरूको साथमा मैले सकेको भूमिका निर्वाह गर्नेछु भन्ने प्रतिबद्धता व्यक्त गर्दै म यो कार्यक्रम जुन यहाँहरूको समापन छ, यहाँहरूले जुन सबैजना जो सरिक रहनुभयो, सबैको महत्त्वपूर्ण यो सहभागिता रह्यो, योगदान रह्यो, तपाईँहरूको योगदानप्रति पनि विशेष आभार धन्यवाद व्यक्त गर्दै आगामी दिनमा फेरि तपाईँ हामी यस्तै गरी भाषा, साहित्य र संस्कृतको जगेर्ना गर्ने दिशामा हामी एकै ठाउँमा उभिनेछौँ भन्ने विश्वास अपेक्षा व्यक्त गर्दै मेरो भनाइ यही राख्ने अनुमति चाहन्छु। हस्त, धन्यवाद। धन्यवादाः महानिर्देशकवर्याः। इतः परं प्रमुखातिथ्यम् अलङ्कुर्वतां महेशसन्न्यासाश्रमस्य अध्यक्षाणाम् अष्टोत्तरसहस्रश्रीकाणां स्वामिपादानां रमणानन्दगिरिवर्याणां मन्तव्यस्य समय आसीत्, परं सद्य एव तत्र अन्तःसञ्जाले विच्छेदस्य कारणेन स्वामिपादाः अपि विच्छिन्नाः सञ्जाताः सन्ति। तेन इतः परम् अहं कार्यक्रमस्य अन्ते प्राप्तोऽस्मि। इतः परम् अस्याः सभायाः सभापत्यम् अलङ्कुर्वतः जयतु संस्कृतमिति संस्थायाः भागवती प्रदेशाध्यक्षान्, विद्यावारिधिकान्, प्राध्यापकान् नारायणप्रसाद खनाल महाभागान् स्वमन्तव्येन साकं सभायाः विसर्जनं कर्तुम् अनुरोधामि। स्वस्य बहुवीनां त्रुटीनां कृते पौनः पुण्येन क्षमां याचमानः अहं शिवराजलामिछाने इतो भिक्षायस्त भवामि। अस्तु, जयतु संस्कृत। नारायण प्रसाद खनाल महाभाग। ओम नमो नमः। श्रूयते श्रूयते। हरिः ओम तत्सत्। भागवती प्रदेश स्तरीय संस्कृत संभाषण प्रशिक्षण कार्यक्रमस्य प्रमुख अतिथि महोदयाः
महत्वपूर्ण निर्देशनं प्रदत्तवन्तः महानिर्देशकाः वैकुण्ठप्रसाद अर्याल महोदयाः महेश संस्कृत विद्यापीठस्य प्राचार्याः विद्यावारिधिकयुताः श्रीमद् गुरुप्रसाद सुवेदी महाभागाः जयतु संस्कृतम् इति सभायाः केन्द्रीय सचिवः विद्यावारिधिकः श्रीमन् नवराज कट्टेल महाभागाः एतेषां सर्वेषां कृते मम नमस्कारः अस्ति। जयतु संस्कृतं संस्थायाः हीरक जयन्ती महोत्सवान्तर्गतस्य अस्य संस्कृत संभाषण कार्यक्रमस्य आरम्भः उपप्राध्यापकेन शिवराज लामिछाने महाभागेन आसन ग्रहण पुरस्सरं विहितः। अस्मिन् क्रमे नैमिषारण्य गुरुकुलस्थैश्छात्रैः वैदिक मन्त्रैः स्वस्ति वाचनं कृत्वा कार्यक्रमः अग्रे सारितः। ते सर्वे धन्यवादार्हाः। जयतु संस्कृतम् इति संस्थायाः केन्द्रीय सचिवेन विद्यावारिधियुतेन श्रीमन् नवराज कट्टेल महोदयेन हीरक जयन्ती कार्यक्रमस्य उद्देश्यं प्रकाशितवान्। ततः परं प्रमुख प्रशिक्षणेन विद्यावारिधियुतेन महेश संस्कृत विद्यापीठस्य प्राचार्येण गुरुप्रसाद सुवेदी महोदयेन अस्मिन् जूम प्रशिक्षण कार्यक्रमे संयोजितान् प्रशिक्षार्थिनः संस्कृत संभाषण कार्यक्रमम् आरब्धम्। एतेन महाभागेन अत्यन्तमेव सरलेन प्रकारेण साभिनयं संस्कृत संभाषणस्य प्रशिक्षणं प्रदत्तम्। सर्वेपि सहभागिनः सञ्जाताः। अहं नित्यं संस्कृतं पठामि, सदा संस्कृतं वदामि, संस्कृतं सम्यक् ध्यायामि, अतः संस्कृतमातरम् अभिवादनं करोमि इति प्रशिक्षार्थिनं बोधयित्वा अभिवादन प्रकारोऽपि तेभ्यः ताभ्यश्च प्रदर्शितः। एवमेव रीत्या सुवेदी महोदयेन प्रायः घण्टामेकं सम्भाषण प्रयोगः छात्रैः छात्राभिश्च प्रश्नोत्तरविधिना विहितः। गीतम् एकं प्रस्तुत्य श्रवण भाषण पठन लेखन एव संस्कृत संभाषण सारमिति च स्थापितम्। अतः प्रथम दिवसस्य संस्कृत संभाषण प्रशिक्षण कार्यक्रमः अत्यन्तमेव फलदायी लाभदायी च जात इति मे मनः प्रसन्नमिति विभावयामि। अस्मिन् कार्यक्रमे सहभागिनः सर्वेपि जनाः अनुरुध्यन्ते दैनिक रूपेण नियमित संभाषण प्रशिक्षणे संलग्नाः भवेयुः। अवश्यमेव भवन्तः संस्कृत संभाषणे सशक्ताश्च भवेयुः। संस्कृत भाषणं कर्तुं शक्नुयुः। इयं संस्कृत भाषा अपि नेपाली भाषा इव भाषा अस्ति। भाषा तु संभाषणेन एव ज्ञायते। यथा नेवारी, हिन्दी, नेपाली, अवधी, मैथिली तत्र अवरुद्धं जातं नारायण महाभागानां संभाषणे सशक्ताः भवेयुः। इयं संस्कृत भाषा अपि नेपाली भाषा इव भाषा एव अस्ति। भाषा तु संभाषणेन एव ज्ञायते। यथा नेवारी भाषा, हिंदी भाषा, नेपाली भाषा, अवधी भाषा, मैथिली भाषा भाषिणां समाजे बालकाः परस्परं खेलन्ति, क्रीडन्ति, भाषां च अन्योन्येषु शिक्षयन्ति, परस्परं विवदन्ति, पुनः पुनः क्रीडन्ति, कूर्दन्ति, पुनः पुनः संभाषयन्ति। सर्वेषां भाषाः सर्वे जानन्ति। अतः भाषायाः ज्ञानं भाषणेन एव भवति इति निश्चयः भवति। अस्मिन् कार्यक्रमे संलग्नाः सर्वेपि भूमिकाकाराः धन्यवादेन गौरववर्धनं क्रियन्ते। विशेषतः अस्याः संस्थायाः केन्द्रीय सचिव महोदयाः, सहयोगिनः प्राध्यापकाः धन्या इति वदन् इयं महत्वपूर्णा उपलब्धियुता च स्यात् इति इयं सभा उपलब्धिपूर्णा च स्यात् इति कामयमानः सभामिमाम् अत्रैव समापयामि।
ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। जयतु संस्कृतम् जयतु संस्कृतम्। पूर्णमदः पूर्णमिदं पूर्ण